सीतापदे राम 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 राम। श्री राम नाम संकीर्तन की जय। ஸ்ரீபதியான சீதாராமனுடைய பூர்ண அடுக்கிற விசேஷத்தில் நடந்து வரக்கூடிய ஸ்ரவண யக்ஞத்தில் நடந்து வருகிற ஸ்ரீமத் மூலபாராயணத்தில் சப்தாக யக்ஞம் மூலபாராயணத்தில் பாகவதம் 11வது ஸ்கந்தம் பூர்த்தி அடைந்தது. இப்போ 12வது ஸ்கந்தம் முதல் அத்தியாயம் பாராயணம் பண்ணோம். ஓம் நமோ பகவதே வாசுதேவாய ஸ்ரீமத் பாகவத மகாபுராணம் துவாதச ஸ்கந்தः அத பிரதமாத்தியாயः. ஆதிவாச்ச சதாமணுகதே கிருஷ்ணே யத்வம்ச விபூஷணே कास्य वंशाभवत् प्रत्याम एतद् आचक्ष्व मे मुने श्रीसुवाच यो अन्त्यः पुरञ्च यो नामः भाव्यो बाषत्रदो नृप दास्यामात्यस्तु ससुनुगः हत्वः स्वामिनमात्मजं प्रत्योतसंख्यम राजानमः गतः यत् पालकः सुतः विशाखयोपस्तत्सु तत्पुत्रः पपितः राजकस्ततः नन्दिवर्तनस्तत्पुत्रः पञ्चः प्रत्योदना इमे अष्टत्रिंशोत्तरशतं मोक्षन्ते पृथिवीं नृपाः शिशुनागस्ततः भाव्यः काकवर्णस्तु तत्सदः क्षेमधर्मः तस्य सुधः क्षेत्रज्ञ क्षेमधर्मजः विधिसारः सुतस्तस्य आजातशत्रु भविष्यति दर्पकस्तत्सुतः भाविः दर्पकस्याजयः स्मृतः नन्दिवर्तन आजेयो महानन्दिः सुतस्ततः शिशुनागः दशैवैदे षष्ट्युत्तरं शतत्रयं समावक्षन्ते पृथिवीं कृतश्रेष्ठः कलौ नृपाः महानंदे सदो राजन सोत्रिगार्भो उद्भवो बलि महावत्मपदिः शास्त्रिनन्तः शत्र विनाशकृत्य ततः नृपः भविष्यन्ति सूत्रप्रायः ताधार्मिकः स एकछत्रं प्रतिम अनुल्लङ्घितं शासनः शासिष्यति महापद्मः तृतीय एव भार्गवः अस्य शास्त्रः भविष्यन्ति सुमाल्यप्रमुखा सुधाः ये इमां वक्ष्यन्ति महिम राजनः स्म शतं समः नमनन्तान् त्वजकश्चित् प्रपन्ना उत्तरिष्यन्ति तेषाम् अभावे जगति मौर्य भोक्ष्यन्ति वै कलहो स एव चन्द्रगुप्तं वै त्वजः राज्ये अभिषक्ष्यति तत्सुतवारिसारस्तु ततश्च अशोकवर्तनः सुयशो सुयशा भविता तस्य सङ्गतः सुयशः पुसुतः साली सुगस्य ततस्तस्य सोमशर्मा भविष्यति सतन्वाम ततस्तस्य भविता तत् बृहत्तरः मौर्यः ह्येते तसद्रुवा सद्त्रिंशच्छदोत्तरं समावक्षन्ते पृथिवीं कलः गुरुकुलोद्भः हत्वा बृहत्तरं मौर्यं तस्य सेनापतिः कलव पुष्पमित्रस्य शुङ्गाक्व स्वयं राज्यं करिष्यति अग्निमित्रस्य ततस्तस्मात् सुज्येष्ठो भविष्यति वासमित्रः वत्रकश्च पुलिन्तपविदा ततः ततः दोषः भूतस्तस्मात् वज्रमित्र भविष्यति ततः भागवतस्तस्मात् देवभूतिरिति श्रुतः शृङ्गदशैः वक्षन्ते भूमिं वर्षशताधिकम् अध कन्वाणीयं भूमि यास्यत् अल्पगुणानुर्भ संगम हत्वा देव बोधिम खन्भः अमात्यस्तु कामिनं स्वयं करिष्यते राज्यं वसुदेवः महामतिः तस्य पुत्रस्तु भूमित्रस्तस्य नारायणसुतः नारायणस्य पपितः सुशर्मा नाम वृषदः आन्वायना इमे भूमिं चत्वारिंशश्च पञ्चचः सदानिः त्रीणि भक्षन्ति वर्षाणं च कलौ युगः हत्वः कान्वम सुशर्माणां तत्प्रत्यः वृषलो बलि राम भक्ष्यन्त्रजादीयः कश्चित् कालम् असत्तमः कृष्णनामाद तत्पादः भविदः पृथिवीपतिः। श्रीशान्त कर्णसत्पुत्रः पौर्णमासस्तु तत्सुतः लम्बोदरस्तु तत्पुरस्तस्मात् चिबिलको नृपः चिबिलघात् आडमानस्तु तस्य च अनिष्टकर्मा हालयस तलः तस्य सात्पथः पुरुषवीरस्य तत्पुत्रस्ततो राजः सुनन्तनः चकोरो बहवो यत्रः शिवस्मादिरिन्दमः तस्यापि गोमतिपुत्रः प्रियमान्य भविता ततः मेधसरः शिवस्कन्दः यज्ञस्ते तत्सुतस्ततः वदयस्तत्सुतः भाव्यचन्द्रव्यज्ञः सोलोमति यद् चत्वार्यत् शतानि च षट्पञ्चाशश्च पृथिवीं वक्ष्यन्ते पुरणन्तः शब्दा वेदभिर आवृत्त्यः दशः
गत्तविनो दवः कङ्गः षोडश भूबालः भविष्यन्ति अधिलोलुभः ततो अष्टः यवनः भाव्यः चतुर्दश दुरुष्कगाः भूयोदश उरण्डाश्च मौनः एकादश ईपतु एते वक्षन्ति पृथिवीं दशवर्षशतानि च नवादिकामच्च नवदिम मौनः एकादश स्थितिं वक्षन्ति अब्धशतान्यङ्ग त्रीणि तैः संस्कृते ततः गिलिगिलायमन्त्रुपदयो ओदनन्तः तः भाङ्गिरः शिशुनन्तिस्थः तत्प्रातः यशोनन्तिः रवीरः इत्येतव हि वर्षशतम भविष्यन्ति अधिकानि सत् देशां त्रयोदश सुतः रविदारश्च बाक्लिकः पुष्पमित्रादः राजन्यः दुर्मित्रा अस्य तदैव च एककाल इमे भूपः शब्दान्तरः शब्दकौशलः विदुरपदयो भाव्यः निषादस्तद येभिः मागदानं तु पविदः विस्पस्पुर्जि पुरञ्जयः करिष्यत्यपरः वर्णन पुलिन्तयदुमत्रकान् प्रजाश्च ब्रह्मभूयिष्ठः स्थापयिष्यति दुर्मतिः वीर्यवाण शत्रमुत्पात्य पद्मवत्यं सवैपुरिः अनुगङ्गामप्रायगं गौतमं भक्ष्यति मेदिनीं सौराष्ट्रवन्द्याभिराश्च सुरः अर्पुतमालवाः रात्या तिजः भविष्यन्ति सूत्रप्राय जनाधिपः सिन्धोष्णतलं चन्द्रबाहं कौन्तीं काश्मीरमण्डलं भक्षन्ति सूत्रात्यात्या म्लेच्छश्चाब्रह्म वत्सः तुल्यकाला इमे राजनं म्लेच्छ प्रायश्च भूप्रतः एते आदर्माणः बल्गुदास्ति ब्रह्मञ्जवः श्रीबालगोत्पचक्ताश्च परदारधनाद्रदाः उदितस्तमितप्रायः अल्पगायुषः असंस्कृतः क्रियाहीनः रजस तमसा आवृतः प्रजास्तः भक्षयिष्यन्ति म्लेच्छः राजन्यरूपिणः तन्नादस्तः जनपदस्य तच्चीलाचारवादिनः अन्योन्यतो राजविश्चः शयम यास्यन्ति पीडिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे प्रथमाध्यायः श्रीहरे नमः षष्ठमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द जय जानकीकान्तस्मरणं जय जय राम राम अथ तृतीयाध्यायः श्रीशुकोच अधश्चाणदिनं धर्मः सत्यं शौचं समातकः कारणवर्णराजन् नङ्क्षत्य आयुर्बलं स्मृतिः वित्तमेव खलु नृणम जन्माचार गुणोदयः धर्मन्यायव्यवस्थायां कारणं बलमेव हि ताम्बत्याभिरुचिर्हेतुर्मायैव व्यावहारिके स्थित्यपुंस्ते शक्तिः सतिर्प्रत्ययसूत्रमेव हि लिङ्गमेव आसमख्यात अन्योन्यापत्तिकारणम् आवृत्त्यः न्याय दौर्बल्यं पाण्डित्ये चाबलम्बचः अनत्यदेव असाधुत्वे साधुत्वे तम्बयेव तुः स्वीकारे एव चोत्पाहे स्नानमेव प्रसादनं द्वरे वाज्यजनं तीर्थं लावण्यं केशतारणम् उदरं वरदा स्वार्थः सत्यत्वे दाष्ट्यमेव हि दाक्ष्यं कुटुम्बपर्णं दशो अर्थे धर्मसेवनं धर्मः प्रजाभिर्दुष्टाभिराहिर्नः शितिमण्डले ब्रह्मवित्तशत्रुसूत्राणां यो बलि भविता नृपः प्रजा लुप्तः काचन्य निग्रणैर् दस्युधर्मिभिः आचिन्न दारत्रविणः यास्यन्ति गिरिकारणं शाखं मूलां विषश्रौत्रं फलपुष्पाष्टिभोजनः अनावृष्टः विडङ्क्षन्तिः दुर्भिक्षकर पीडितः शीतबाधा अथवा प्रावृत्तिं हिमैर् अन्योन्यतः प्रजाः श्रोत्रभ्यां व्याधिभिश्चैव सन्तप्स्यन्ते च चिन्तयः त्रिंशतिर्वर्षाणि परमायुः खलु नृणां क्षीयमाणेषु देहेषु देहिनां खलिदोषतः वर्णाश्रमवदाम धर्मः नष्टः वेदपदे नृणां पाखण्डप्रचुरः धर्मः प्रस्युप्रायेषु राजसु चौर्यान्तृतं वृथा हिंसा नानावृत्तिषु वैन्द्रसुः श्रोत्रप्रायेषु कर्णेषु चाकप्रायसु धेनुषु गृहप्रायेषु आश्रमेषु यवनप्रायेषु पन्तुषु अणुप्रायसु औषधीषु समीप्रायेषु स्नाशुषु विद्युत्प्रायेषु गिमेकेषु शून्यप्रायेषु सत्पशु युक्तं खलु वधप्राये जनेतु करधर्मिणी धर्मत्राणाय सत्पदः भगवान् अवतरिष्यति चराचर गुणर्विष्णुर्ईश्वरस्य अखिलात्मनः धर्मत्राणाय साधनं जन्म कर्मापणुत्तये संबलक्रामं मुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुयस्य सह कल्गिः प्रादुर्भविष्यति अस्वमासुकम् आरुह्य देवदत्तं जगत्पतिः असना असाधु दमन अष्टैश्वर्य गुणान्वितः विचरन्ना आसना शून्यां हयेन अर्पतिमत्युतिः
ध्रुवलिङ्गच्छदः दास्यन कोडिसः निखनिष्यतिः अत देशम भविष्यन्ति मनांसि विशतानि त्वयि वासुदेव अङ्गरागादि पुण्यगन्धानिल स्पृशाम बहुरजानपदानं बहिः अदेस्पखिलदस्युषु देशं प्रजा विसर्गस्थः स्तविष्टः सम्भविष्यतिः वासुदेवे भगवति सद्मूर्तौ प्रतिस्थितिः यदावतीर्णः भगवान् खल्गिर्धर्मपदिर्हरिः कृतम भविष्यति तथा प्रजासूदिश्च सात्विकिः यथा चन्द्रस्य सूर्यश्च ततः दृश्य बृहस्पति एकरासो समेष्यन्ति तथा भवति तत्कृतं यो अदितः वर्तमान हे भविष्यन्ति च पार्थिवः वेद उत्तेषतः प्रोक्तः वंशीयः सोमसुजयोः आरभ्यः भवतो जन्मः यावन्नन्दाभिषेचनम् एतद्वर्षसहस्रन्तु शतं पञ्चदशोत्तरं सप्तऋषीणां तुग्यौ पूर्वौ दृश्यते उदितौ दिवि वयोस्तु मध्ये नक्षत्रं दृश्यते यत् समं दिशि देनैत ऋषयो युक्तस्य दृष्टन्त्यप्तशतं मन्त्रिणां ते तृतीयः द्विजाकाले अदनः चाश्रितामघाः कृष्णभगवदबाणः कृष्णाख्यासव दिवं गतः तथा विशत् कलिर्लोकमपावेत् यत् रमते जनः यावत् सपादपद्माभ्यां स्पृशन्नास्ते रमापतिः तावत् कलिर्वहि पृथिवीं पराक्रान्तं न चासुगत् यदा देवर्षयः शब्दः महासुः विचरन्तिः तदा प्रवृत्तस्तु कलिर्द्वादशाब्द शतात्मकः यदः महाप्यो यास्यन्तिः पूर्वाषाढां महर्षयः तथानन्तरं प्रवृत्त्येष कलिर्वृत्तिं गमिष्यति यस्मिन् कृष्णो दिवं यादस्य तस्मिन्नेव तथा हनि रविवर्णं कलियुगम् इति राहुः पुरावितः दिव्याप्तानां सहस्रान्ते चतुर्थे पुनः कृतं भविष्यति यथा नृणं मनः आत्मप्रकाशकम् इत्येष मानववंशः यतः संख्यायते भुविः ततः वेदसूत्रविप्राणं तस्ता यज्ञया युगे युगे हे देशं नाम लिङ्कानां पुरुषाणां महात्मनां पदामात्रावशिष्टानां कीर्तिरेव स्थिता भुविः देवाभिः सान्तुनप्रादा मदच्चेक्ष्वाकुवंशजः अलाभक्राम आसादः महायोगबलान्वितौ लाभिहत्यः कलेरन्ते वासुदेवान् शिक्षितव वर्णाश्रमयुधं धर्मं पूर्ववत् प्रतीष्यतः यदं त्वेतात्वापरञ्च कलिश्चेदे चतुर्युगमानः क्रमयोगेन भुविः प्राणिषु वर्तते राजन्येते मया प्रोक्त नरदेवस्तथा परे मम ममत्वं कृत्वान्ते इत्ते मम निधनं गताः फिर विट्टु भस्म संख्यांते राजानाम्नः अवि यस्य बोधतर्कृते स्वात्तं किं वेदः नर्य यदः कथं सेयम् अहन्तावद्भुः पूर्वैर्मेः पुरुषे ततः मन्पुत्रस्य च बौद्धस्य मत्पूर्वः वंशजस्य वा तेजः आवन्नमयं कायं गृहीत्वः आत्मदया अभूताः मह्यम् अमदया चौभौ हित्वान्ते आदर्शनं गताः ये भूपतियोः राजन् पुञ्चन्ति भुवमोजसा कालिनित्य कृतः सर्वे कथा मत्रः कथासु च इति श्रीमद्भागवते महापुराणे संहितायां द्वादशस्कन्धे तृतीयाध्यायः श्रीहरेण नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द अथ तृतीयाध्यायः श्रीसुवाच प्रस्वात्मने जयः व्याक्रान् नृपान् हसतिर्पूर्यम् अहमः विचिकीर्षन्ति मृत्योः क्रीडनखा नृपाः काम एष नरेन्द्राणां मोघः स्यात् विदुषामभिः येन पेणभूमे पिण्डे ये आदि विश्वविदान्तपः पूर्वं निर्जित्य षड्वर्गं जयश्यामः राजमन्त्रिणः ततः सचिवपौराप्त हरीन्द्राणस्य कण्ठहान् एवं क्रमेण च श्यामः पृथ्वीं सागरमेघलाम् इत्याशावत् हृदया न पश्यन्तन्तिके अन्तकम् समुद्रवर्णं दृष्ट्वा मां विशन्त्यप्तिमोजसा केदात्मजयस्तयैदन् मुक्तिरात्मजये फलं यां विशुश्चैव अणवस्तत्सुताश्च पुरत्वः कदा यथा कथं चित्तेम्रां मां जेष्यन्त्य अबुद्धयः मत्कृते पितृपुत्राणां पात्राणां चाविग्रहः जायते ह्यसदं राजः ममतापत्तचेतसां ममैवेयं मही कृष्णः नतेः मूढेति वादिनः स्वर्तमानः विदोतन्ति म्रियन्ते मत्कृते नृपः पृथुः पुरूरवा कादिनहुषः भरतार्जुनः मान्दाता सखरो नाम राम कट्पङ्कुसतुन्दुः रघुः तृणवेन्तरे ययादिश्चः सर्जादिः सन्तनुर्ययिकयः भगीरथः कपडयास्प ककुस्तः नैषधो नृगः हिरण्यकशिपुर्पुत्रो रावणो लोहरावणः नमश्च शम्बरः भौमः हिरण्याक्षो आदतारकः अन्यच्च बहवो दैत्या राजनैः महेश्वरः सर्वे सर्वविदसूरः सर्वे सर्वजिताजितः ममतम मयि अवर्तन्तः तत्त्वचैर्मर्त्यधर्मिणः कदावशेषकारिणः यकृततः कदा विभो कदा हिमस्तः गजतः मही यसम विदाय लोकेषु यशः परेयुषम विज्ञानवैराग्य विवक्षया विभुः वचो विभूतिर्न
नदु पारमार्थ्यं यस्तुत्तमश्लोक पुराणवादः सङ्गीयते अभीक्ष्णम् अमङ्गलग्नः तमेव नित्यं शृणुयात् अभीक्ष्णं कृष्णे अमलं भक्तिमभिप्सदमानः। राजवाच केनोपायेन भगवान् खले दोषान् खलो जनः वेदमेष्यन्त उपचितस्तन्मे ब्रूहि यथा मुने युगानि युगधर्मंश्च मानं प्रलयकल्पयोः कालस्य स्वररूपस्य गदिम विष्णुर्महात्मनः। शिशुवाच हृदय प्रवर्तते धर्मश्चतुष्पात् तज्जनित्रः सत्यं दया तपोदानमिति पादानिभोर्नृपः सन्दुष्टकरुणामैत्रः शान्तः तान्दस्तितिक्षवः आत्मरामः समर्थशप्रायसः श्रमणाञ्जनः तेदायं धर्मपादानं दुर्यांस हीयते जनशः अधर्मपादिर अनृत हिंसा असन्तोष विग्रहे तथा क्रियादवोनिष्ठः नादिहिंसा न लम्पटः त्रैवर्गिकास्त्रयी वृत्तः वर्णः ब्रह्मोत्तरा दव सत्यदयादानेषु अर्थं हर्षति द्वापरे हिंसा दुष्ट्य द्वेषे धर्मस्य अधर्मलक्षणैः यशस्विनः महाशालः स्वाध्याय अध्ययने रताः पाठ्यः कुटुम्बिनो हृष्टवर्णः शतध्वजोत्तरः हलोत्ति धर्महेतु नाम दुर्यांसः अधर्महेतुभिः येदमाणैः श्रीयमाणः स्यन्ते अस्वापि विनङ्क्षति तस्मिन् लुप्तः दूरचरा निर्दयः शुष्कवैरिणः दुर्भगः बुर्दर्शंश्च श्रोत्रदासोत्तरात् प्रजाः सत्त्वं रजस्तमेधिः दृश्यन्ते पुरुषे गुणाः कालसञ्चोदितास्ते महि परिवर्तन्ते आत्मनः प्रभवन्ति यदा सत्त्वे मनोबुद्धिन्द्रियाणि च तदा कृतयुगम विद्याज्ञानमे ज्ञाने तपसि यत्रुचिः यदा धर्मार्थकामेषु भक्तिर्भवति देहिनां तदा त्रयः रजोवृत्तिर् यदि जानीहि बुद्धिमन् यदा लोभस्त्वसन्तोषो मानो दम्बादय मत्सरः कर्मणामच्चापि काम्यानां तावरं तत् रजस्तमः यतः मायान्तृतं तन्त्रा यत्र हिंसा विषादनं शोकं मोहो भयं दैन्यमस्य तामसस्पदः तस्मात् श्रुत्रदृशो मध्यः श्रुत्रवाक्या महाशनः कामिनः वित्तहीनश्च स्वैरिण्यश्च श्रियासदिः दास्योत्कृष्टः जनपदः वेदः पाखण्डदूषितः आजानश्च प्रजापक्षः कृष्णोदरपरात्विजाः अव्रत वडव असौचः भिक्षपस्थः कुटुम्बिनः नवस्विनो ग्रामवासः न्यासिनो अत्यर्थलोलभः ह्रस्वकाय महाहार ऊर्यपत्या गदह्रियः सरस्वत्कडुग भाषिण्यश्चौर्यं मायूरसाहसः पणयिष्यन्ति वैश्वत्रः श्रीराडः किराडः गूढकारिणः अनावत्यपि वंशन्ते वार्तां साधुजुगुप्सितां पदिञ्चक्षन्ते निर्द्रव्यं प्रत्यः अप्याखिलोत्तमां प्रत्यं विपन्नं पदिः कौलं गाश्चावयस्विनी पितृप्रातृसुकृत्यादिन हित्वः सौहृदं सौहृदः अनन्तृश्यालसंवाद दीनास्त्रिणः खलो नरः सत्तः प्रतिगृहीष्यन्ति तवोवेशोपजीविनः धर्मं रक्ष्यन्ति अधर्मज्ञः आदृह्योत्तम आसनं नित्यमुत्पक्तमनसो दुर्भिक्षकरहर्षिताः निरन्नहे बोतले राजन् अनावृष्टिपया उदराः वासो अन्नपानाशयन् शयनं व्यवायन् स्नानभूषणैः हीनः पिशाच सन्दर्शः भविष्यन्ति खलु प्रजः अलोकाहिनिके अभ्यर्थः विगृह्य त्यक्तसौहृदः त्यक्षन्ति च प्रियान् प्राणान् हनिष्यन्ति स्वगानवि न रक्षिष्यन्ति मर्जः स्थविरः पितरावपि वर्तन सर्वार्थकुशलान् श्रुतः शिष्णोत्तरम्बराः राजन् जगदां परं गुरुं त्रिलोकनाथनाथ पादपङ्कजं प्रायेण मध्यः भगवन्तमच्युतं यक्ष्यन्ति पाखण्डे विपिने चेदसः यन्नामदैक्यं म्रियमाण आतुरः पतत् स्खलन् वा विपशो गृह्णन् पुमान् विमुक्तकर्मार्कल उत्तमां गतिं प्राप्नोति यक्ष्यन्ति सदं खलौ जनः हंसां खलिकृतान् दोषान् द्रव्यदेशात्मसम्भवान् सर्वान् हरति चित्तस्थः भगवान् पुरुषोत्तमः श्रुतसङ्कीर्तितः श्रुत्यादः पूजितश्चातुर्दो अपि वा दृढामदृणोति भगवान् हृत्स्थो जन्मायुधा अशुभं यदा ह्यम्निः स्थितो भक्ष्णिर्दुर्वर्णम् अन्तिदार्द्रजम् एवम् आत्मगतः विष्णुर्योगिनाम् अशुभाशयम् इत्यातप प्राणनिरोधे मैत्री इत्याभिषेकं यदतानजप्यैः नात्यन्तसत्यं लभते अन्तरात्मा यदा हृदिस्ते भगवत्यनन्ते तस्मात् सर्वात्मना राजन् हृदिस्थं कुरु केशवं म्रियमाणः ह्यवहितस्ततो यासि परां गतिं म्रियमाणः अवित्येयुः भगवान् परमेश्वरः आत्मभावं नयत्यङ्गः सर्वात्मः सर्वसंशयः फलेदोषनिधे राजन् नास्ति ह्येको महान् गुणः
कीर्तनादेव कृष्णस्य मुक्तसङ्गः परं व्रजेत् हृदये यत्यायुधो विष्णुं त्वयादायं यजुतो मगहि त्वापरे परिचर्यायां खलु तत् हरिकीर्तनात् यदि हरिकीर्तनात् तत् हरिकीर्तनात् इति श्रीमद्बाहुले महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे तृतीय अध्यायः। श्री हरे नमः श्री हरे नमः श्री हरे नमः श्री हरे नमः। गोपिकार्जुनस्मरणं गोविन्द गोविन्द जय जानिकान्तस्मरणं जय जय राम राम। अथ चतुर्थ अध्यायः। श्रीसुवाच हास्ते परमान्वादि त्रिपरार्थ अवधिर्नृ कथितो युगमानं च शृणुः कल्पलयापि चतुर्युगसहस्रमच्चः ब्रह्मणो दिनमुच्यते न कल्पो यत्र मानवश्चतुर्दश विषम्पदे तदन्ते प्रलयस्तावन् ब्राह्मणे शास्त्रिरुदाहृदा तयो लोका इमे तत्र कल्पन्ते प्रलयाय हि एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वदृक् सेदे अनन्तासनो विश्वम् आत्मसात्कृत्य चात्मभूः त्रिपरार्थे त्वधिक्रान्ते ब्रह्मणः परमेष्ठिनः तदा प्रकृतिः शब्द कल्प्यन्ते प्रलयाय हि एषः प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु सङ्गाधः विकाधः उपसादिते पर्जन्य शतवर्षाणि हि भूमः राजन्न वर्षतिः तदा निरन्यह्यन्यन्नम भक्षमाणः सुधातिताः स्वयं यास्यन्ते शनैः कालेनोप तदा प्रजाः सामत्वदैहिकं भौमो रसम सामर्थ्यको रविः तस्मिभिः पिबदे गोर्हे सर्वं नैव विमुञ्चति ततः संवर्तको वह्निः सङ्घर्षणं मुहोत्थितः दहत्यनिल वेकोत्तः शून्यान् भूविवराणद अवर्जदः समन्तस्थः शिखाभिर्वह्निसूर्ययोः विदह्यमानं विपात्यण्डं तक्तकोमयं पिण्डवत् ततः प्रचण्डपवनो वर्षाणाम् अधिकं छदं परः सामर्थ्यः बाधिः तुम्रमुखं राजस आवृतं ततः मे कुलान्यङ्गः चित्रवर्णान्यनेकशः शतं वर्षाणि वर्षन्ति नतन्ति तपसस्मणैः तदैव बोधकं तस्वं ब्रह्माण्ड विवरान्तरं तदा भूमिर्गन्धगुणं वसन्त्यापभूतप्लवे गन्तकन्तात् पृथिवी प्रलयत्वाय कल्पते उपां रसमदो तेजस्दा लीयन्ते अध नीरसाः रसते तेजरूपं वायुस्तत्र हितं तथा लीयते चानले तेजः वायुकं रसते गुणं सवै विशदिकं राजस ततश्च नपसो गुणं शब्दं रसति बोधादिर्नवस्तमुलीयते दैजसश्चेन्द्रिय अन्यङ्ग देवान् वैखारिको गुणैः महान् रसत्य अहङ्कारं गुणः सत्पातयश्चदं रसते अव्याकृतं राजन् गुणान् कालेन चोदितं न तस्यः कालवावयविः परिणामादयो गुणः अनात्यनन्तमव्यक्तं नित्यं कारणमव्ययं न यत्र वाचो न मनो न सत्त्वं तमोरजवः महदादयो अपि न प्राणबुद्धीन्द्रियदेवतः वा न सन्निवेशः कलहो लोककल्पः न स्वप्नजागरन् च तत् सुषुप्तं सगं नगं जलं बोरनिलयो अग्निर्कः संसुप्तचर्चून्यं पदप्रगतर्क्यहं तन्मूलपदं पदमामनन्ति अयप्राकृतिकः ह्येषः पुरुषव्यक्तयोर्यदा सक्तयः सम्प्रलीयन्ते व्यवशः कालवित्रतः पुत्रेन्द्रियार्थरूपेण ज्ञानं वादि तदाश्रयं पृश्यत्वा व्यतिरेकाप्याम् आद्यन्तं वत् अवस्तु यत् देवचक्षुश्च रूपं च ज्योतिषः न पृथक् भवेत् एवं देहि गानिः मात्राश्च न स्युरन्यताम् आतुर्दात् भक्तचाहरणं स्वप्नः सुषुप्तिरिति उच्यते मायामात्रमिदं राजन् नानात्मं प्रत्यगात्मनि यथा जलतरा व्योम्नि भवन्ति न भवन्ति च ब्रह्मणीतम तथा विश्वम् उदयाप्ययात् सत्यं ह्यवयवः प्रोक्तः सर्वावयविनामिह विना तेन प्रदीयेरन् पडस्येवाङ्गस्तन्तवः यत् सामान्य विशेषव्याप्याम् अवलप्येद सप्रमः अन्योन्यम् अवाशयात् सर्वम् अत्यन्तवत् अवस्तु यत् विकारक्यायं मानहाभिः प्रत्यगात्मानम् अन्तरः न निरूप्य अस्त्यनुरपि स्याच्चेश्चित् समः आत्मवत् न हि सत्यस्य नानात्मम् अविद्वान् यदि मन्यते नानात्मं चित्तयोर्यत्वं ज्योतिषोर्वादयोरिव यदा हिरण्यं बहुधः समीयते तभिः क्रियाभिर्व्यवहारवर्त्मसु एवं वचोभिर्भगवान् अधोक्षजः व्याख्यायते लौकिकवैदिकैर्जनैः यतः गणो अर्कप्रभुः अर्कदर्शितो हर्कंशभूतस्य चक्षुषस्तद्मः एवं तहं ब्रह्मगुणस्तदीक्षतो ब्रह्मांसकस्यात्मन आत्मवन्तः गणो यदार्कप्रभोः विदीर्यते चक्षुस्वरूपं रविमीक्षते तथा यदा ह्यहङ्कार उपाधिरात्मनः जिज्ञासया नश्यति तस्कनुस्मरेत् यदैवं वेदेन विवेकहेतुनः माया अहङ्कारण आत्मबन्धनं
चित्पाच्युतात्मानं भवो अवतिष्ठते तमाहुरात्यन्तिकम् अंग संप्लवम नित्यतः सर्वभूतानां ब्रह्मादीनां परन्तपः उत्पत्ति प्रलया वेगे सूक्ष्मज्ञः संप्रचक्षते कालस्वदो जैवेनासु क्रियमाणस्य नित्यतः परिणामिनाम् अवस्थास्थ जन्म प्रलय हेतवः अनात्यन्तवदानेन कालेन स्मरमूर्तिनः अवस्था नैव दृश्यन्ते विगतिः ज्योतिषामिव नित्यः नैमित्तिकश्चैव ततः प्राकृतिको लयः आत्यन्तिकश्च कथितः कालस्य अतिरितृषि एताकुलश्रेष्ठजगत्पितादुर्नारायणस्य अखिलसत्त्वताम्नः लीलाकथास्ते कथितः समासतः काक्ष्यनः राजो अप्यभितादुमीशः संसारसिन्धुम् अधिदुस्तरम् उत्तिष्ठो नाप्य प्लवो भगवत्पुरुषोत्तमस्य लीलाकथारसन् निषेवनम् अन्तरेणः पुंसपपत्ति विविधदुःख दवार्तितास्य पुराणसंहितां येतम ऋषिर्नारायणो अव्ययः नारदाय पुराप्राह कृष्णत्वयि वायुनाय सह स वै मह्यम महाराज भगवान् पातरायणः इमं बाहवतीं प्रेतः संहितां वेदसंहितां एतां वक्ष्यत्यसौ बुसोद ऋषिभ्य नैमिषालये दीर्घसत्रे गुरुश्रेष्ठसम्पृष्टः सौनकादिभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां द्वादशस्कन्धे चतुर्थाध्यायः श्री हरिर्नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द अथ पञ्चमाध्यायः श्रीसुगोवाच अत्रानुवर्ण्यते अभीक्ष्णं विश्वात्मः भगवान् हरिः कस्य प्रसादश्च और ब्रह्मा रुद्रः क्रोधसमुद्भवः तं तु राजन् मरीष्येतिः पशुपत्तिमिमां जहि न जातः प्रागबोध अद्यः देहवत्तं न नङ्क्ष्यसि न भविष्यसि पुत्रपौत्रादि रूपवान् बीजाङ्गुरवत् देहादिर्व्यतिरिक्तः यदा नरः स्वप्नक्यतः शिरश्चेतम् पञ्चत्वात्यात्मनः स्वयं यस्मात् पश्यति देहस्य तदा आत्मः ह्यजो अपरः घटे पिण्डः यदा आकाश स्यात् यदा पुरा एवं देहे मृदे जीवः ब्रह्म संवर्त्यते पुनः मनः सृजति वै देहान् गुणान् कर्माणि सात्मनः तन्मनः सृजते माया ततो जीवस्य संस्कृतिः स्नेहादिष्टान् अवत्यग्नि संयोगः यावदीयते तददेवस्य देवत्वम् एवं देहकृतपवः रजसत्त्वतमो प्रत्यः जायते अद विनश्यति तत् न तत्रात्मा स्वयं ज्योतिर्यो व्यक्तयो परः आकाश इव चादारो ध्रुवम् अनन्तोपमस्तमदः एवम् आत्मानम् आत्मस्थम् आत्मनैवामृष प्रभुः बुद्ध्या अनुमानं गर्भिण्य वासुदेवानुचिन्तया चोदितविप्रवाक्येन न त्वां दक्षति दक्षः मृत्युवः नोपदक्ष्यन्ति मृत्युना मृत्युमीश्वरम् अहं ब्रह्म परं धाम क्वा ब्रह्म अहं परमं पदम् एवं समीक्षन् आत्मन्यादाय निष्कले दशन्तं दक्षतम बाधे तेरिहणम विषाणनिः न दक्षसे शरीरं च विश्वमच्च पृथगात्मनः एतत्यगतं तातः यथा आत्मः पृष्ठवान् नृप हरिर्विश्वात्मनश्चेष्टम किं भूयः शोधमिच्छसि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे ब्रह्मोपदेशो नाम पञ्चमाध्यायः श्री हरिर्नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द अथ षष्ठाध्यायः सुतवाच एतन्न संज्ञा मुनिना अभिहितं परीक्षित् व्यासात्मजेन निखिलात्मदृशा समेन तत्पादमूलमुपसृत्य तदेन मोत्नः पत्ताञ्जलिं स्तम् इदमाह स विष्णुरातः राजवाच सत्तास्मि अनुगृहीतास्मि भवता करुणात्मना श्रावितयश्च मे साक्षात् अनादिनितनो हरिः नात्यद्भुतमहं मन्ये महदाम् अच्युतात्मनाम् अज्ञश्रुतावदप्तेषु भूतेषु यतनग्रहः पुराणसंहितां यदम् आश्रोष्मः भवतो वयं यस्यम् खलुत्तमश्लोको भगवान् अनुवद्यते भगवंस्तक्षकादिभ्यो नृत्यप्यन्न पिपेम्यहं प्रविष्टो ब्रह्म निर्वाणम् अभयं दर्शितं त्वया अणुजानीहि मां ब्रह्मण वाचं यच्चाम् अधोक्षजहे मुक्तकामाशयं चेत् प्रवेश्य विसृजाम्यहम् असुन् आख्यानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदं सुदुवाच यद्यक्तस्तम् अनुज्ञाप्य भगवान् पातरायणिः जगामपेक्षभिः साकं नरदेवेन पूजितः परीक्षितपि राजर्षिः आत्मानम् आत्मना समादाय परं प्रत्यावस्पन्तासुर् यदा दरुः प्राकुले बर्हिष्यासेनो गङ्गाकूले उदङ्मुखः ब्रह्मबोधमहायोगे नित्सङ्गच्छिन्न संशयः तक्षक रहितो विप्रः कृत्येनः चतुर्सूनुना अन्तकामनृपं गच्छन् तदर्श प्रति काश्यपं तं दत्त्वयित्वा द्रविणेन निवर्त्य विषहारिणं द्विजरूपप्रदेच्छन्नः कामरूप अदर्शन् नृपं ब्रह्मबोधस्य राजस्य देहो
अहिकरलाग्निना अभो भस्मसात्व सत्यः पश्यतां सर्वदेहिनम् आहाकार महानसित्तगोपिके दिक्षु सर्वतः विस्मिता ह्यभवन् सर्वे देवासुरनरादयः देवदन्तवयो यदर्गन्धर्वाप्सरसो जगुः बभ्रुषु पुष्पवर्षाणि विबुधा साधुवादिनः जनमेजः स्वपितरं सुप्तः दक्षक भक्षितं यदा जहाव संकृत्य नागान् सच्च सहत्यचहि सर्वसत्रे समेताग्नम दाह्यमानान् मनोरकान् दृष्पेन्द्रम वय सम्यक्न दक्षकः शरणं यः अपस्कंस दक्षकं तत्र जाजा पारीक्षितो त्वचान् उवाच दक्षक कस्मान्नः दह्येतुरहादमः तं गोपा यदि राजन्त शक्रः शरणं माहतं तेन संस्तम्भितः सर्वस्तन्वा तस्मान् अग्नौ न पतत्यसौ पारीक्षित इति स्वत्वः प्राहत्व च उदारतिः सखेन्द्रस्तक्षको विप्रानग्नौ किमिति पाच्यते तत्सत्त्वा आजुहुर्विप्रः सखेन्द्रम दक्षकं मघे दक्षकासु पतस्तेः सखेन्द्रेण वदत्वतः इति ब्रह्मोदितः क्षेभिः स्थानादिन्त्र प्रचारितः बभूव सम्प्रान्त मदिः स विमानः स दक्षकः तं पतन्तं विमानेन सह दक्षकम् अम्बरात् विलक्याङ्ग्रसः प्राह राजानन्तं बृहस्पतिः तैष तया महिष्येन्द्र वदमर्हति सर्पराट् यनिनः पीदम् अमृतमद वा अजरामरः जीवितमरणं जन्तुर्गतिः स्वेनैव कर्मणः राजंस्तदहन्योः राजान्यस्य प्रदाता सुखदुःखयोः सर्वचौराग्नि विद्युत्य श्रुतजात्यादिभिर्नृप पञ्चत्वमुच्यते मृच्छते जन्तुर्भक्तः आरब्धकर्म तत्र तस्मात् सत्रमिदं राजन् शान्तियेदा अभिचारिकं सर्वा अनागसो दक्तः जने दृष्टं हि भुज्यते सुदवाच यत्र स तदैत्याह महर्षिर्माणिकन् वचः सर्वसत्रात् उपरतः पूजयामास वाक्पदिं सैषा विष्णुर्महामाया वाच्याया लक्षणा यया मुख्यन्त्यस् एवात्मबोधा बोधेषु गुणवृत्तिभिः न यत्र तंविद्यवयः विराजितः माया आत्मवादे असकृतात्मवादिभिः न यत्विपादः विविधस्तदाश्रयोः मनश्च सङ्कल्प विकल्पवृत्ति यत् न यत्र सृजतो वयो परमश्रयश्च जीवस्त्रिभिरन्वितस्तहम् अतिदत्त उत्सादितं वाद्यवादकं निषिध्यः चौर्मिन् विरमेत् स्वयं मुनिः परं पदं वैष्णव मामणन्ति तत्त्व अन्यदिः नेदित्यतत्व उत्सुषुक्षपः अशस्य दौरात्म्यमनन्य सौहृदः तदवगुख्यावसिदं समाहितः दे एतत् अधिगच्छन्ति विष्णुयत् परमं पदम् अहं ममेति दौर्जन्यं न येषं देहगेहजम् अधिवादंस तिदीक्षेतः नावमन्येत कञ्चन न चैमं देहमाश्रित्य वैरं कुर्वेद केनचित् नमो भगवते तस्मै कृष्णाय अहुण्डमेधसे यत्पादां बृहत्याणात् संहिताम् अत्यकामिमां सौनकुवाच बैलादिभिर्व्यासशिष्यैर् वेदाचार्यैर्महात्मभिः वेदाश्च कथिता व्यस्ता एतत् सौम्याभिदेहिनः सदुवाच समाहितात्मनः ब्रह्मणः परमेष्ठिनः नित्याकाशात् अभुन्नादः प्रतिरोधात् विभाव्यते यदुपासनया ब्रह्मण योगिनः ब्रह्मणमात्मनः द्रव्यक्रियाकारवाक्यमत्वा यान्त्यपुनर्भवम् ततः अभूत् त्रिवृतोङ्कारो य अव्यक्तप्रभवस्वराट् यत्र लिङ्गम भगवत ब्रह्मणः परमात्मनः शृणोति यमं स्फोटं शब्दश्रोत्रश्च शून्यदृक् येन वाक् यज्जते यस्यः व्यक्तिराकाश आत्मनः स्वधाम्नः ब्रह्मणः साक्षात् वाचक परमात्मनः स सर्वमन्त्रोपनिषत् वेदबीजं सनातनं संस्त्रयो वर्णः आकारात्य प्रगत्वः दाज्यन्ते यस्त्रयोः भाव गुणनामार्थप्रत्ययः ततः अक्षर समाम्नायम् असृजत् भगवानचः अन्धस्तस्मस्पर्श तस्वदीर्घादिलक्षणं तेन अस्तु सदृहो वेदंस चातुर्भिः वदनैर्विभुः सव्या हृदि कान् स ओङ्कारंस चातुर्होत्र विवक्षया पुत्रानात्यापयित्तांस्तु ब्रह्मऋषिण ब्रह्मभोविदान् तेतः धर्मोपदेष्टारः स्वपुत्रस्य समाधिसन्नते परम्परैः प्राप्तांस्तत्तच्छिष्ये तदव्रतैः चतुर्दिकेष्वतव्यस्तः त्वावराधव महर्षिभिः श्रीनायुषः श्रीनसत्त्वान् दुर्मेदान् यक्षकालतः वेदान् ब्रह्मर्षिव्यस्यन् हृदिस्ताच्युतचोदिताः अस्मिन् अप्यन्तरे ब्रह्मन् भगवान् लोकपावनः
प्रमे सात्य लोकपालिर याचितः धर्मगुप्तैः पराशरात् सत्यवत्याम् अंशां स कलया विभुः अवतिर्नः महाभाग वेदं चक्रे सदर्विदम ऋक् अदर्भ यजुः साम्नां राशीन् उत्तृत्य वर्गसः सदसः सकिता चक्रे मन्दिरमणिगणा इव दासं चतुरः शिष्यान् उपाहूय महामतिः एकैकां संहितां ब्रह्मन् एकैकस्मै ततो विभुः पैलायः संहितामाद्यं बहुचाख्याम् उवाचः वैशम्पायन संज्ञायः एकदाख्यं यजुर्गणं साम्नां जैमिनिये प्राह ततः छन्दोकसंहिताम् अथर्वाङ्गिरसं रामः स्वशिष्याय सुमन्तवे पैलः स्वसंहितां मुरुमुचे इन्द्रप्रमिदये मुनिः पाष्कलाय च स्वाप्याः शिष्येभ्यः संहितां स्वगाम् चतुर्थव्यस्त्योपाध्यायः याज्ञवल्क्याय भार्गवः पराशराय अग्निमित्रे इन्द्रप्रमितिः आत्मवान् हत्यापयत् संहितां स्वाम पाण्डुकेयं ऋषिं कविं अस्य शिष्यदेवमित्रः स्वपर्यादित्य वोचवान् सागर्यसत्सुतः स्वां तु पञ्चतः व्यस्के संहितां वात्स्यमुत्कलं साली गोमल्यशिशिरेष्पतात् जातकन्या शतशिशः सन्निरत्तम स्वसंहितां बालाकवैज वैदाल रजेभ्यः ततो मुनिः बाष्कली प्रतिसाहाभ्यः बालगिल्याख्य संहितां चक्रे बालायनि वज्रः कासारश्चैव तां ततः अह्रचा संहिता ह्यतः येभिर्ब्रह्मर्षिभिर्तृदाः स्वद्वैतत्स छन्दसां व्यासं सर्वपापैः प्रमुच्यते वैशम्पायन शिष्यावैः चरकात्पर्यवो अभवन् यच्चर ब्रह्महत्यां हः श्रवणं स्वगुरोर्वर्ततं याज्ञवल्क्यस्य शिष्यः आहाहो भगवन् कियत् चरितन् अल्पसाराणं सरिष्य अहं सदश्चरं यत् गुरुतप्त्यः कुपितः याख्यलं पया विप्रापमन्त्रः शिष्यः मतातीतं त्यजास्पिति देवराजसदस्व अविच्छत्त्वा यजुषां गणं ततो कथः वद मुनिः तत्र शस्तान् यजुर्गणान् यजुं च तित्रा उद्वह तल्लोलपदया आदुः तैत्तिरिः यजः शागः आसन् सुपेशलः याज्ञवल्क्यस्ततः ब्रह्मन् सन्तां सदि अधिकवेशयन् गुरुरादित्यमानः सुपतस्ते अर्कमेश्वरं याज्ञवल्क्यवाच ओं नमो भगवते आदित्याय अखिल जगदाम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विध बोधनिगायाणां ब्रह्मादिस्तम्भपर्यन्तं पन्द्यन्तनाम् अन्तर्हृदयेषु बहिरपि चाघास युववादिना व्यवदीयमानो भवानेक एव क्षणलव निमेष अवयवो उपचितं संवत्सर गणेनाभाम् आदान विसर्गाप्याम् इमां लोकयात्राम् अनुपहति यतः वाव विबुधशवः स वितरतस्तपत्यानुसवण अहर आम्नायं विविधनोपदिष्टमानं नाम गिलदुरितः वचन बीजावपज्जनः भगवतः समविधीमहि तपणमण्डलं ये वावः स्थिरचर निगराणं निजनिकेतनानां मन इन्द्रिय असुगणान् अनात्मनः स्वयं आत्मान्तर्यामी प्रचोदयति ये एवं लोकमधिम् अधिकारालं वदन अंधकार संज्ञा जगर ग्रहगिलितं वदकमिव विच्छेदनम् अवलोक्य अनुकम्पया परमकारुणिक उत्ताप्य हर अनुसवनम श्रेयसे स्वधर्माख्य आत्मा अवस्थाने प्रवर्तयत्यपनि पतिरिवा असाधु नाम भयम् उदीरयन् नडति परद आशा बालिस्तत्र कमलः केशान् जलिर्भिर् उपहृदार्हणः अधः भगवस्तवः शरणनलिनयुगलमत्रि भुवन गुरुभिर्वन्दितम् अहमयादं याम यजु काम
उपसरामीति सुतवाच एवं स्तुतः स भगवान् वाजुरूपतरोः हरिः यजुंष्य यामानि मुनिये अदत्त प्रसादितः यजुभिर् आहुरोच्चारः दशपञ्च सतिर्विभुः जकृहुर्वाजसन्न्यस्तः खान्वमाद्यन्दिनातयः जयमिनः सामकस्यासित् सुमन्तस्तनयो मुनिः सुन्मांस्तु तत्सदस्ताप्याम् एकैकां प्राहसंविदां सुगर्मः चापि तस्यशः सामवेदधरुर्महान् सकर्षसंविदा वेदमचक्रे साम्नं तदोत्थचः किरण्यलाभकौसल्यः भविष्यञ्जिश्च सुगर्मणः शिष्यः चक्रुहतश्चान्यः आवन्त्यः ब्रह्मवित्तमः उदिच्यः सामघा शिष्य आसन्न पञ्चशतानि वैः भविष्यञ्ज्या आवन्त्यश्चापि तांसः प्राच्यान् प्रचक्षते लौहाक्षिर्माङ्गली कुल्यः कुसीतः कुक्षिरेवच्च भविष्यञ्जि शिष्य जकृः संविदास्ते सदं गतः हिरण्यनाभस्य चतुर्विंशति संविदाः शिष्यवोचः स्वशिष्येभ्यः शेषा आवन्त्य आत्मवान् इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां द्वादशस्कन्धे वेदशाख प्रणयनं नाम षष्ठाध्यायः श्री हरिये नमः शं गोपिका जीवनस्मरण गोविन्द अथ सप्तमोऽध्यायः श्रुतवाच आदरवृत्तसुमन्तस्थः शिष्यमाध्यापयत् स्वकां संविदां स्वाभिः पश्यपत्याय वेददर्शाय चोक्तवान् ब्रह्मबलिर्मोदोषः पिप्पलायनी वेददर्शस्य शिष्यस्ते पत्य शिष्यानतः शृणु कुमुदः शुनको राजब्रह्मन् त्याजलिश्चाप्यादर्वित् अप्रह शिष्यो अदाङ्गिरसः सैन्दवायन एव च अधिकेदं संविधेत्वेः सावन्याद्यस्तथा परे नक्षत्रकल्पशान्तिश्चः कश्यप अङ्गिरसादयः एदे आदर्वणाचार्य शृणुः पौराणिका न मुने त्रय्यारुणिः कश्यपश्चः सावर्णिरकृतव्रणः वैशम्पायन हारितो षट्पैः पौराणिका इमे अधीयन्त व्यासशिष्यात् संविदां मत्पितुर्मुखात् एकैकाम् अहम् एतेषां शिष्यः सर्वः समत्यगां काश्यपाहं च सावर्णिं रामशिष्याकृतवर्णः आदिमहि व्यासशिष्यास्य सदस्रो मूलसंहितः पुराणलक्षणं ब्रह्मर्षिभिर्निरूपितं शृणस्वः बुद्धिमाश्रित्य वेदशास्त्रानुसारतः सर्गः अस्याद विसर्गस्य वृत्तिः लक्षान्तराणि च वंशानि चरितं तं संस्था एतदपाश्रयः तस्भिर्लक्षणैर्युक्तं पुराणं तत्वितो पितुः केचित् पञ्चविधं ब्रह्मन् महदल्पव्यवस्थया अव्याकृतगुणक्षोभान् महतस्त्रिवृतो अहमः भूतमातेन्द्रियार्थाणां सम्भवः सर्ग उच्यते पुरुषानुगृहीतानाम् एतेषां वासनामयः विसर्गायम समाहारोः बीजात् बीजं सराचरं वृत्तिर्बोधाने निबोधनमाचराणाम् आचराणि च यथास्वेन नृणां तत्र चोदनयाभित्वा रक्षाच्युतावधारेह विश्वस्यासु यानु युगे युगे मध्य ऋषि देवेषु हन्यन्ते यैस्त्रयीत्विषः मन्वन्तरमनुदेवः मनुपुत्रः सुरेश्वरः ऋषियो हंस अवतारश्च हरिः षड्विधमुच्यते राक्त्यं ब्रह्म प्रसूतानां वंशस्त्रैकालिकान्वयः वंशानुचरितं तेषां दत्तं वंशतराश्च ये नैमित्तिकः प्राकृतिकः नित्यः आत्यन्तिको लयः संस्कृतिकविभिः प्रोक्ता सदुदास्य स्वभावतः एतदेवास्यः सर्गादे अविद्याकर्मकारकः यं चाणुशयनं प्राहुरव्याकृतम् उदापरे व्यतिरेकान्वयः यस्यः जागृत स्वप्न सुषुप्तिषु मायामयेषु तद्ब्रह्म जीववृत्तिस्वभाषयः पदार्थेषु यदा द्रव्यं सन्मात्रं रूपनामसु बीजादिपञ्चतासु ह्यवस्थासु युधायुधं विरमेत यदा चित्तं हित्वः प्रत्यत्रयं स्वयं योगेन महः तदात्मानं वेदेहाय निवर्तते एवं लक्षणलक्ष्यानि पुराणानि पुरावतः मुनिः अष्टादश प्राहुः शुल्लकानि महान्ति च ब्राह्मं पात्मं वैष्णवं च शैवं लिङ्गं सकारणं नारदीयं भागवतमाग्नेयं स्कन्धसंहितं भविष्यं ब्रह्म वैवर्तं मार्कण्डेयं सभामणं वराहं माचम कौर्मं च ब्रह्माण्डाख्यम् इति तिष्ठत् ब्रह्मनिधं समाख्यातं सागप्रणयनं मुने शिष्यप्रशिष्याणां ब्रह्मतेजो विवर्तनं
ಇದು ಶ್ರೀಮದ್ ಬಾಹುದೇ ಮಹಾಪುರಾಣೆ ಪಾರಮಹಂಸ ಸಂಹಿತಾಮೇ ವೇದಪಾದಸ್ಕಂಧೆ ಸಪ್ತಮಾಧ್ಯಾಯಃ ಶ್ರೀ ಹರೇ ನಮಃ ಶರಣಃ ಗೋವಿಂದಾರ್ಜುನಸ್ಮರಣ ಗೋವಿಂದ ಗೋವಿಂದ ಅದಾಷ್ಟಮಾಧ್ಯಾಯಃ ಶ್ರವಣೋವಾಚ ಸ್ವೋತಜೀವಚರಂ ಸಾಧುಃ ವದನೋ ವದತಾಂ ಪರಃ ಪರಂ ತಮಸ್ಕ್ಯಭಾರ್ಯ ಪ್ರಮದಂ ಋಣಂ ತ್ವಂ ಪಾರದರ್ಶನಃ ಆಹುಶ್ಚರ ಯುಷಂ ಋಷಿಂ ಬೃಹಂಡತನಯಂ ಜನಾಃ ಕಲ್ಪಂತೆ ಉರ್ವರಿದೋ ಯಃ ಕಸ್ತಮಿದಂ ಜಗತ್ ಸಭಃ ಅಸ್ಮತ್ಕುಲೋತ್ಪನ್ನಃ ಕಲ್ಪೆ ಅಸ್ಮಿನ್ ಭಾರ್ಗವರ್ಷಭಃ ನೈವಾದನಾಭಿಬೋಧನಂ ಸಂಪ್ಲವಃ ಕ್ವಾಭಿः ಚಾಯತೆ ಏಕಃ ಯವಾರ್ಣವೆ ಪ್ರಾಮ್ಯೇನ ತತಶ್ಚ ಪುರುಷಂ ಕಿಲಃ ಬಡವತ್ರ ಪುರುಪಡೆ ದೋಗಂ ಸ್ವಯಾನಮತ್ವೇಗಂ ಅದ್ಭುತಂ ಏಷನ ಸಂಶಯೋ ಭೂಯಾನ ಸ್ವತಃ ಕೌತೂಹಲಂ ತತಃ तं ನಶ್ಚಿಂತೆ ಮಹಾಯೋಗಿನ ಪುರಾಣೇಷ್ವಪಿ ಸಂವದಃ ಸ್ವತವಾಚ ಪ್ರಶ್ನಸ್ತ್ವಯಾ ಮಹರ್ಷಿ ಅಯಂ ಕೃತಃ ಲೋಕ ಪ್ರಮಾಪಃ ನಾರಾಯಣ ಕದಾ ಯತ್ರ ಗೀತಃ ಕಲಿಮಲಾಭಃ ಪ್ರಾಪ್ತತ್ಯಜಾತಿ ಸಂಸ್ಕಾರಃ ಮಾರ್ಕಂಡೇಯ ಪಿತುಕ್ರಮಾತ್ ಸಂದಾಂಶ್ಯಾದಿತ್ಯಧರ್ಮಿಣಃ ತಪಸ್ವಾಧ್ಯಾಯ ಸಂಯುತಃ ಬೃಹದರಃ ಸಂತೋ ಜಡಿಲಃ ಗಲ್ಗಲಾಂಬರಃ ಪಿಪ್ರತ್ ಕಮಂಡಲಂ ತಂದಮಂ ಉಪವಿದಂ ಸಮೇಘಲಂ ಕೃಷ್ಣಾಜನಂ ಸಾಕ್ಷಸೂತ್ರಮ ಕುಶಾಂಶ್ಚ ನಿಯಮತ್ತಯೇ ಅಗ್ನ್ಯಾರ್ಕಗುರು ವಿಪ್ರಾತ್ಮ ಸ್ವರ್ಚಯನ್ ಸಂಜಯೋರ್ಹರಿಂ ಸಾಯಂ ಪ್ರದಸ್ಸ ಗುರವೇ ಪೈಕ್ಷ್ಯಂ ಆಹೃತ್ಯ ವಾಕ್ಯತಃ ಉಭುಜೆ ಪೂರ್ವಣಿಕ್ಚಾದಃ ಸಕೃನ್ನಃ ಚೇದುಭೂಷಿತಃ ಏವಂ ತಪಸ್ವಾಧ್ಯಾಯ ಪರಃ ವರ್ಷಾಣಮಯುಧಾಯುಧಂ ಆರಾಧಯನ್ ಋಷಿಕೇಶಂ ಜಿಕ್ಷಿಃ ಮೃತ್ಯುಂ ಸುಧರ್ಜಯಂ ಬ್ರಹ್ಮ ಪ್ರಕೃರ್ಭವಃ ದಕ್ಷೋ ಬ್ರಹ್ಮಪುತ್ರಾಶ್ಚ ಯೇ ಪರೇ ಹೃದೇವ ಪಿತೃಬೋಧಾನಿಃ तेन सन् अति विस्मितः यत्तम बृहत्पदतरस्य तपस्वाध्याय संयमः हत्यावधोक्षुजम वियोगः स्वस्त क्लेशान्तरात्मना तस्यैव किञ्चिदस्यत्तम महायोगेन योगिनः व्यतिजाय महानकारः मन्वन्तरषडात्मकः एतत् पुरन्दर ज्ञात्वा सप्तमे अस्मिन् किलान्तरे तपविशङ्कितः ब्रह्मणारेऽपि तत्विकादनम् अन्तराप्सरः कामं वसन्तमलयानिनौ मुनिः प्रशयामास रजस्तोकमदव तदा देवहिक तदा श्रमं जग्मुर्हि मात्रे पार्श्व उत्तरे पुष्पपत्तनदी तत्र चित्राख्यः च शिलाप्रभो अथाश्रमपदं पुण्यं पुण्यत्रम अदाञ्जितं पुण्यत्वच फलाकीर्णं पुण्य अमलजलाशयं मत्त प्रमरसङ्गीतं मत्त कोकिलगोचितं मत्त बर्हि नडाडोपं मत्त त्वचकुलाकुलं बाह्य प्रविष्टातः हिमनिर्जर शीघ्रान् सुमणोभिः परेष्वक्तः वा अभावुक्तं पयन् स्मरन् उत्त्यच्छन्द्रनिः निशावक्त्रः प्रबालस्तपकादिभिः गोपत्रमुलता जाले तत्रासीत् कुसुमाकरः अन्वीयमाणः कन्तर्भिर्गीतवादित्र युतकः अदृश्यदात् वचावेषु वचावेषु स्वश्रीयुतपतिः स्मरः तत्वाक्तं समुपासीनं तत्र सक्लकिङ्करः मीलिताक्षं उदादर्शं मूर्तिमन्तं दिवाणलं तन्द्रस्वास्थ्य वरदहस्तगादः कायका चकुः मृदङ्गवीणा पणवये वाद्यं चक्रमनोरमं छन्दते हस्तं स्वधनुषि कामः पञ्चमुखं ततः मधुर्मणः रजस्तोग इन्द्रप्रत्यभिकम्पयन् क्रीडन्त्यः पञ्चकस्थल्या कन्दुके स्तनगौरवात् प्रसमुत्तिग्न मध्यायः केशत्विंशंसितत्सजः यतस्ततो प्रमातृष्टे चलन्त्या अणुकन्दुकं वायुजहर तत्पाशः सूक्ष्मं त्रिडीतमेखलं विसर्ज तथा बाणं मत्वात्तं स्वजितमस्परः सर्वं तत्र भवन्मोहम् अणिशस्य यदोत्यमः तयित्तम् अवकुर्वन्तः मुनिस्तत्तेजसा मुनिः तह्यमाणः निभप्रदः प्रभत्याहि युवाल्पगाः इदिन्द्राणचरेर्ब्रह्मन् दर्शितः महामुनिः यन्नाहत् अहमो पावन् तच्चित्रं महत्सुः दृष्ट्वा निस्तेजसं कामं सगणं भगवान् स्वराट् श्रुत्वा अनुभावं ब्रह्मर्षिर्विस्मयं समकात् परं तस्य युञ्चितस्यत्तम तपस्वाध्याय संयमः अनुग्रहाय अविरासीन् नरनारायणो हरिः दवः शुक्लकृष्णव नवकञ्चलोचनव चतुर्भुजः कौरव वल्गलाम्बरौ पवित्रपाणिः उपवीतकम विकृतकमण्डलं दण्डमृजं च वैणवं पद्माक्षमालामुद जन्तुमार्जनं वेदं च साक्षात्तप एव रूपिणौ नवत्फलिर्वर्णपिसङ्गरोचिषः प्रांशु तदनः विभुदर्शवार्चितौ देवः
तरुचिन्न नामङ्गेन दण्डवत् स तत्स सन्दर्शनानन्त निवृत्त अत्यन्तर्याशयः पृष्ठरामाशपूर्णक्षुणसेह दावुदीक्षितम् उत्तय प्राञ्जलिः प्रह्वः औत्सुत्यात् आशिषन्निव नमो नम ईदीशाणुः बभाषे गत्कथाक्षरः दयोरासनम् आदायः पादयोर् अवनिज्यच्च अर्हनेन आनुलेपेन धूपबाल्येन अपूजयत् सुखमासनम् आसीनः प्रसादापि मुखो मुनि पुनराणम्य पादाप्यं गरिष्ठाविदम् अब्रवीत् मार्कण्डेय उवाच किं वर्णये तवे बहु यदुतिर्यदो आसु सम्बन्तते तमणुवाङ्मणयन्त्रियाणि स्पन्दन्ति वहि तदनुप्रताम् आज सर्वयोश्च स्वस्याप्यदावि भजताम् असि वावपन्तुः मूर्ति मे भगवतः भगवस्त्रित्वक्यः क्षेमाय तावविरमाय च मृत्युचित्यै प्राणः विपश्य विदुमन्यधनुर्यदेदम षष्ठः पुनर्गससि सर्वमिवोर्ननाभिः तस्या विदुःस्तरचरेदसिदु अङ्घ्रिमूलम् यस्तमन्न कर्मगुणकालरुच स्पृशन्ति यत्वस्तवन्ति निनमन्ति यजन्त्यभिक्ष्णम् ध्यायन्ति वेदहृदयः मुनयस्तदाब्द्यै नान्यं दवाङ्घ्रि उपनयात् अववर्गमूर्तेः क्षेमं जनस्य परितो विधीय ईशपत्मः ब्रह्मः विवेद्यलमतो त्रिपरात्तदिष्ण्यः कालस्य देख्यमुतः तत्कृतबौद्धिकानां तात्वै भजाम्यरुथ धियस्तवः पादमूलं यद्वेदमात्मसदि चात्मगुरोः परस्य देहात्यवार्तम् असदन्त्यम् अभिज्ञमात्रं विन्त्यति दर्शि सर्वं मनीषितात्मं सत्त्वं रजस्तमेदिश तवात्मपन्तः मायामयः स्थितिलयोदय हेदवस्य लीला तदा यदपि सत्त्वमगि प्रशान्त्यै नान्दृणम व्यसनं मोहबीयश्च याप्यां तस्मात् तवेह भगवन् तथावघानं शुक्लां तनुं स्वदयितां कुशला भजन्ति यत्सान्पतः परशुरूपं वसन्ति सत्त्वं लोको यदो अभयं बुधात्मसुखं न चान्यत् तस्मै नमः भगवते पुरुषाय भूम्नः विश्वाय विश्वगुरवे परदेवतायै नारायणाय ऋषये च नरोत्तमाय हंसाय संयतिगिरे निगमेश्वराय यम्बै न वेद विदुदाक्षपदेन प्रमत्तिः सन्तं स्वसुखेषु असुषु श्रुत्यपि तृक्पदेषु तन्मायया आवृतमदे स वो एव साक्षात् आत्यस्तवा किल गुरो उपसाद्य वेदं यत्तर्षणं निकम आत्मरः प्रभासं मुख्यन्ति यत्र कवयाजपरा यजन्तः तं सर्ववादविषय प्रतिरूपशीलं वन्ते महापुरुषमात्म निगूढबोधम् इति श्रीमद्भागवते महापुराणपारमहंस्यां संहितायां द्वादशस्कन्धे अष्टमोऽध्यायः श्री हरेण वैष्णवः गोपिका जीवनस्मरणं गोविन्द गोविन्द अदनोमोऽध्यायः सुदवाच संस्कृतो भगवानित्तम मार्कण्डेय निधिमदः नारायणः नरसगप्रेतः प्रगत्पहं श्रीभगवानुवाच बभुः ब्रह्मर्षिवर्यासि चित्त आत्मसमाधिनः मयि भक्त्या अणपायन्यः तपस्वात्याय संयमैः वयं तु परिदुष्टः स्मः तत् बृहत्प्रदचर्यया वरं प्रदिच्य वर्तन्ते वरदेशात् अभीप्सितं ऋषुवाच जितं ते देवदेवेश प्रपन्नात्यहाराच्युत वरेणैदावतालं न यत् भवान् समदृश्यतः गृहीत्वा अजादयोस्कः श्रीमत्पादाब्जदर्शनं मनसा योगभक्तेन स भवान् मे अक्षगोचरः अदाप्यम्बुजपत्राक्षः पुण्यश्लोक शिखामणिः दक्ष्य मायां यजा लोकसपालः वेद सत्पितामह सदवाच इति ऋतुहाच्युतः कामऋषिणः भगवान् मुनिः तथेति स्मयन् प्रागात् पदर्याश्रममीश्वरः तमेव चिन्तयन् अर्थं ऋषिः स्वाश्रम एव च वसन् अज्ञार्कः सोमाम्बु भूवायु वेदात्मसु ध्यायन् सर्वत्र च हरिम भावद्रव्यै अपूजयत् क्वचित् पूजां विशस्मारः प्रेम प्रसरसम्प्लुतः तस्यैकतः प्रगश्रेष्ठ पुष्पपत्रदले मुनिः उपासीनस्य सन्त्यायं ब्रह्मन् वायुरपुन्महन् तं चण्डसप्तम समुदीरयन्तं पालाहुक अन्धपवन् करालः अक्षस्तविष्टः मुमुचस्थलिद्भिः स्वर्णन्तः उच्चैत् अभिवर्षधारः ततः यदृश्यन्त चतुस्समुद्रः समन्ततः स्मादलम् आकृसन्तः समीरवेघुर्मि वीरमुक्रनक्रं महाभयावर्तकबीरघोषः अन्तर्बहिश्चाद्भिर् अदित्युभिः स्वरिः सदहृदाभिरूपदाभिदं
अदाविदं जगत् चतुर्विधमपेक्षः हकात्मना मुनिर्जलाप्लुतं स्मां विमणः समत्र सत् तस्यैवमुत्प्रेक्ष्य ऊर्मिभीषणः प्रपञ्चनः गूर्निद दवार्म दवार्महार्णवः आपूर्यमाणे वर्षद्भिः अम्बुधे समं यथात् तेव वर्षात्रिभिः समं षष्पान्तरिक्षं सतिवहं सभागणं त्रैलोक्यमासीत् सकः दिग्भिः आप्लुतं स एक एवर्वरितः महामुनिः पप्राम विक्षिप्य जडः जडान्तवत् शत्रुपरिदः मकरैस्तिमिङ्गलैर्हुवत्रुदः वीचिनं वस्पताहदः कामस्य पारे फतितः प्रमण्य विमोदिशो न वेद कामत्कां च परिश्रमेषितः क्वचित् गतः महावर्तः तरलस्ताडितः क्वचित् यादभिर्भक्षितः क्वाभिः स्वयमन्योन्यं गादिभिः क्वचित् चर्मः क्वचिन् मोहः क्वचित् दुःखं सुखं पयं क्वचित् मृत्युम् अवाप्नोतिः स्वात्यादिभिरुदात्तितः आयुधायुधवर्षणं सकर्षाणे शतानि च यदि प्रमतस्तस्मिन् विष्णुमाया व्रतात्मनः स कदाचित् भ्रमस्तस्मिन् पृथिव्यः खगोदित्वचः यक्रोधबोधं तत्रुषे परपल्लव शोभितम प्राकुत्तरस्यां सागायां तस्याभिः तत्रुषे शिशुं शयानं पडिके रसन्तं प्रभयातपः महामर्गदस्यां श्रीमत्तवदनपङ्कजं कम्पुक्लेपं महोरस्कं सनासं सन्तरप्रभम स्वासै जत् अडकापादं काम्बुश्रीकर्णदाडितं दाडिमं पितृमातरं वासेश चोणयित सुतास्मितं पद्मकर्पाणनाभाङ्गं प्रत्याहास अवलोकनं स्वासैज बलि संविघ्न निम्ननाभितलोदरं चार्वाङ्गुलिभ्यां पाणिभ्याम् उन्नीय शरणाम्बुजं मुखे निधाय पिप्रन्थो जयन्तं वीक्षविस्मितः तत्तर्शनात् वेदपरिश्रमो मुदः प्रोत्फुल्ल तत्पद्मविलोचनाम्बुजः प्रसृष्टरोमात्पुतं भावशङ्कितः प्रष्टुं पुरस्तम प्रससारबालकं तावन् शिशोर्वै ससिदेन भार्गवः सान्द्रशरीरमशगो यदा विशत् तत्राप्यतः न्यस्तमशष्ट कृष्णसो यतः पुरं मुह्यतदीव विस्मृतः कम्रोदसी बहनान् अत्रि सागरान् प्रेमान् सवर्षणखगुभः सुरासुरान् वनान् देशान् सरितः पुराकरान् केरान् व्रजान् आश्रम वर्णवृत्तयः महान्तिभूतान् यतः बौद्धिकान् यसौ आलं च नाना युगकल्पकल्पनं यत् किञ्चिदन्यत् व्यवहारकारणं ततः स व्यस्सन् सदिवा वासिदं हिमालयं पुष्पवहं शतां नदीं निजाश्रमं ततः ऋषीन् अपश्यत् विश्वं विपश्यन्त् ससितान् शिशोर्वै बहिर्निरस्तः व्यवदल्लयाप्तौ तस्मिन् पृथिव्याः कौतिः प्ररूढं बलं च तत्पर्णपुटे शयानं दोगं च तत्प्रेम सुतास्मितेन निरीक्षितः अभाङ्ग निरीक्षितेन अदतमबालकं वीक्षः तत्राप्यं दृष्टितम् हति अप्ययात् अतिसङ्क्लिष्टः परिष्वक्तुम् अदोक्षजं तावत् स भगवान् साक्षात् योगादेशो गुहाशयः अन्तर्ततः ऋषे सत्यः यदि हानीशं निर्मिता तमन्वत वडो ब्रह्मण शरणं लोकसम्प्लवः तिरोदायि शरणातस्य स्वाश्रमे पूर्ववत् स्थितः इति श्रीमद्बाहुवति महावर्णपालमस्य संहितायां द्वादशस्कन्धे मायादर्शनं नाम नवमोऽध्यायः श्रीहरिनमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द अददशमोऽध्यायः स्वदवाच स एवम् अनुभूयेदं नारायण विनिर्मितम् अयपं योगमायाया तमेव शरणं ययुः मार्कण्डेय उवाच प्रपन्नास्म्याङ्घ्रिमूलं दे प्रपन्नापयदं हरे यन्मायया विपुधः मुह्यन्ति ज्ञानकाशया स्वदवाच तमेव निपृतात्मानं वृषेणः दिव्यपर्यटन् वृत्तान्त भगवान् रुद्रः ततश्च स्वगणैर्वृतः अधोमः तं ऋषिं वीक्ष्य गिरिशं समुपासत पश्यं बहुं विप्रः निपृतात्मेन्द्रियाशयं विपृतशव्रातं वादाबाये यदार्णवं पूर्वस्य तपसः साक्षात् संसिद्धिं सिद्धितो भवान् श्रीभगवानुवाच नैवेच्छत्याशिषः क्वाभिः ब्रह्मर्षि मोक्षमाप्युत भक्तिं परां भगवती लब्धवान् पुरुषाब्जिजे अथापि संवदिष्यामः भवान् येदेन साधनः अयं हि परमो लाभो नृणं साधु समागमः सुतवाच्य ये त्यक्त्वा तम् उपेयायः भगवान् स सदां गतिः ईशानः सर्वविद्यानामीश्वरः सर्वदेहिनां तयोरागमनं साक्षात् ईशयोर्जगदात्मनोः न वेदः वृत्तिरात्मानं विश्वमेव च भगवंस्तत्तभिज्ञाः गिरीशो
योगमायः आविशत् तत् गुहाकाशम वायश्चित्रमिवेश्वरः आत्मन्यपि शिवं तत्त्वं तदित् पिङ्गल जडातरम त्रयक्षम रसभुजम प्रांसम् उत्यन्तमिव भास्करम व्याक्र व्याक्रचर्माम्बरतरम स्थूलकट्माङ्ग चर्मभिः अक्षमाला डमर डमृग कपाल असिदनो सह विप्राणं सकसा बादम विचक्ष्य यदि विस्मितः किमितं कुत येवेदिः समाधिर्विरतो मुनिः नेत्रैः उन्मील्य तत्र से सकणं सोमया आगतम् रुद्रं त्रिलोकैकगुरुं नणामः सरसा मुनिः तस्मै सपद्यं यददत्त सकणाय सहोमया स्वकदासनपात्यास्क्य कान्तशक्तोपतिविगहे आह चात्मानुभावेन पूर्णकामस्क्य देव विभो करवामः किम ईशान येनेदं निर्वृतं जगत् नमः शिवाय शान्ताय सत्त्वाय प्रमृडाय च अजोजषे आप्यघोराय नमस्तुभ्यं तमोजषे सुतवाच एवं सुतः स भगवान् आदिदेवः सदां गतिः वरदुष्टप्रसन्नात्मा प्रकसंस्तम् अपाशद श्रीभगवानुवाच वरं रणेश्वरनकामं वरदेशा वयं त्रयः अमोघं दर्शनं द्वेषं मत्यो यत् व्यन्दितं प्रथमं ब्राह्मणः साधवः शान्तनित्सङ्गोपदवत्सलः एकान्तभक्ता अस्मासु निर्वैरसमदर्शिनः सर्वलोकपालास्तान् पन्त्यर्चन्त्योपासते अहं च भगवान् ब्रह्मः स्वयं च हरिरेश्वरः अदेमयि अच्छते अजय च यदा मन्वपि चक्षते आत्मनश्च जनश्चाभिः तत् युष्मान् अयमीमहि न ह्यस्मयानि तीर्थानि न देवाश्चेदनोर्जिताः देवपणन्त्युलिखालेन योऽयं दर्शनं मात्रतः ब्राह्मणेभ्यो नमस्यामः ये अस्मद्रूपं त्वयिमयं प्रप्रत्यात्म समाधानः दवस्वाध्याय संयमः श्रवणत्व दर्शनत्वाभिः महापादकिनो अभिवः सुत्यरन्नन्त्यतिचाश्चापि किमः सम्भाषणादिभिः सुतवाच इति चन्द्रलामस्यः धर्मगुह्योपबृंहितं वच अमृतायनं ऋषिर्नातृप्यत् कर्णयो पिबन् सचरममायः विष्णुर्ब्राह्मित कर्षितो पृशं शिववाक् अमृत तस्थक्लेशं पंचस्तमप्रवृत्त ऋषिवाच अहो ईश्वरलीलेयं तद्विभाव्यः शरीरिणं यन्नमन्ति ईषदव्यानि स्तुवन्ति जगदीश्वरः तन्मम प्रराह्येदं प्रायः प्रवक्तारश्च देहिनाम् आचरन्तान् मोदन्ते क्रियमाणं स्तुवन्ति च नैतावतः भगवतः स्वमायमयं प्रत्यभिः न दृश्येत अनुभवस्तैर्मायिनः कुहुकमो यदा सश्वेत मनसा विश्वम् आत्मनानुप्रविश्य यः गुणैः कुर्वत्तिरापादि कर्तव्यः स्वप्नदृष्टगतृक् यदा तस्मै नमः भगवते त्रिगुणाय गुणात्मनः केवलाय आत्मदीयाय गुरवे ब्रह्ममूर्तये क्यं वृणे न परमभौमन वरं तत् वरदर्शनात् यद्दर्शनात् पूर्णकाम सत्यकाम पुमान् भवेत् वरमेकं वृणे अदापि पूर्णात् कामाभिवर्षणात् भगवत् अच्युतं भक्तिं तत्परेषु तथा त्वयि सुतवाच हित्यच्युतः अभिष्टुतश्च मरणासूक्तया गिरः तमः भगवान् सर्वया चाभिनन्दितः कामः महर्षे सर्व अयं भक्तिमस्त्वम् अधोक्षजे आकल्पन्तात् यशः पुण्यम् अजरामरदा तदा ज्ञानं त्रैकालिकं ब्रह्मण विज्ञानं च विरक्तिमत् ब्रह्मवचस्विनः भूयात् पुराणाचार्यादास्तु दे सुतवाच एवं वरानसमयः तत्त्वाकात्रयक्षेश्वरः देहे तत्कर्म कथयन् अणुबोधं पुरामुना स्व अप्यवाप्तं महायोगं महिमा भार्गवोत्तमः प्रचरत्य अधुनाप्यत्त हरावेकान्ततामगतः अनुवर्धितं एतत्ते मार्गण्डेयस्य देवतः अनुबोधम भगवतः माया वैभव अद्भुतम हेदत् केचित् अविद्वांसो माया संस्कृतिमात्मनः अनात्यावर्तितं प्रणम कदाचित्कमं प्रत्यक्षते ये एवं वेदत् भृगवद्गीतावर्णितम् अतङ्गपाणिर् अनुभवभावितं संस्थापयत् संस्कृतयाद् तावुभो दयोर्न कर्माशय संस्कृतिर्भवेत् इति श्रीमद्बाहुली महापुराणे संहितायां द्वादशस्कन्धे दशमाध्यायः श्री हरिये नमः श्री गोपिकाजीवनस्मरणं गोविन्द गोविन्द अदि एकादशाध्यायः श्रवणुवाच अदेवम् अर्थं पृच्छामः भवन्तं बहुवित्तमं समस्ततन्त्रान्ते भवान् भागवत तत्त्ववित् तान्त्रिकः परिचर्यायां केवलस्य श्रियपदेः अङ्गोपाङ्गायुधा कल्पयन्ति यथा च यैः तन्नः वर्णय वर्तन्ते क्रियायोगं पुपत्सतम येन क्रिया नैपुण्येन मध्ये यायादं मत्यदां सुतवाच नमस्कृत्य गुरुर्नवक्षे
वैष्णवीरभि या प्रक्तवेदतन्त्राप्त्याम् आचार्यः पद्मजादिभिः मायत्ते नवभिस्तद्भिः स विकारमयो विराट्निर्मिदः दृश्यते यत्र सचिद्गृहे भुवनत्रयम् एतत्त्वहि पौरुषं रूपं वोः पाद्यतो शिरो नभः नाभिसुधिहाक्षिणिः दासे वायो कर्ण यशप्रभोः प्रजापतिः प्रजननमावानो वृत्तिरीशितुः तद्बाहुवो लोकपालः मनश्चन्द्रप्लवो मयमः गत्योत्तरः अधरः लोभः दन्ताद्योत्स्ना स्मयो प्रभः रोमाणि बूर्हा भुम्नो मेघापुरुषमूर्तजः यावान् यमपै पुरुषो यावत्यः संस्थयात्मितः तावन् असौ अभि महापुरुषो लोकसंस्थयः कौस्तुभ व्यपदेशनः स्वात्मज्योतिर्विपत्यजः तत्प्रभः व्यापिनी साक्षात् श्रीवत्समरसा विभुः समायां वनमालाख्यां नानागुणमयं तदत् आसच्छन्दमयं पीतं ब्रह्मसूत्रं त्रिवृत्तस्वरम् स्वरम त्रिवृत्त स्वरम विभक्ति सांख्यम योगम चह देवः मकरकुंटलः मौलिम त्वतम पारमेष्ठ्यम सर्वलोक भयंकरम अव्याकृतम अनंताख्यम आसनम यत् अधिष्ठितः धर्मज्ञानाद्विजुक्तम सत्वम पद्मम विहोच्यते ओजसहो परयुतम मुख्यतत्वम कदां ततत् अपम सत्वम तरपरम तेजस्तत्वम सुदर्शनम नवोनिपम निपस्तत्वम असीम चर्म तमोमयम कालरूपम तनः शांकम ततः कर्ममयेषु बुद्धिम् इंद्रियाणि आहुतिरस्य स्यन्दनम तन्मात्रान् यस्य अभिव्यक्तिम् मुत्रायार्थं क्रियात्मतां मण्डलं देवक्यजनं दीक्षः संस्कारम् आत्मनः परिचर्या भगवता आत्मनो दुर्दक्षय भगवान भगशब्दात्म लीला कमलम मुत्पहन् धर्म यशश्च भगवंश चामरजने अपजत् आदपत्तं तु वैकुण्ठं तुचः तामाकुतोपयम् त्रिवृत्वेदः सुवर्णाख्यो यज्ञं भगवति पुरुषम् आणवायिनी भगवति श्रीः साक्षात् आत्मनो हरेः विश्वक्सेनस्य तन्त्रमूर्तिर्विदितः पार्श्वदादिपः नन्दादयो अष्टव ताश्च दे अणिमात्या हरेर्गुणः वासुदेव संघर्षणः प्रत्यन्न पुरुष स्वयं अनिरुद्ध इति ब्रह्मण मूर्तिव्योः अविधीयते स विश्वस्तेजस प्राप्तस्तुरीय इति वृत्तिभिः अत्यन्द्रियाश्रयं ज्ञानेन भगवान् परिपाप्यते अंकोपाङ्गायुधा कल्पे भगवंस्तच्चतुष्टयम् विभक्तिस्म चतुर्मूर्तिर्भगवान् हरिरेश्वरः त्वजत्वृषभ स एष ब्रह्मयोनिः स्वयं तृक् स्वमहिमा अपरिपूर्णः माया च स्वयैतत् सुहृति हरति पादित्या आख्यायन अवरदाक्षो आवृताक्षो भगवदेवः निरुक्तस्य तत् आत्मलप्यः श्रीकृष्णसखा विष्णुऋषभाव नितृक् विष्णुऋषभ अवनितृक् राजन्य वंशतः अनुभवर्क्य वीर्य गोविंद गोप वनिता प्रत्यगीतः तीर्थश्रवः श्रवणमङ्गल बाह्यप्रत्यान् एदम कल्यः उत्तायः महापुरुषलक्षणम तच्चित्तप्रयतः नक्तं ब्रह्म वेद कुहाशयम शृणुवाच सुखः यतः भगवान् विष्णुराधाय शृण्वतिः सौरो गणोः मासि दानः वसति सद्दगः देशं नामानि कर्मणि संयुक्तानाम् अधीश्वरैः लोहिन सत्तदानम योगम सूर्यात्मनो हरेः सुदवाच अनात्यावित्यः विष्णुरात्मनः सर्वदेहिनम निर्मितः लोकतन्त्रयं लोकेषु परिवर्तते एक एव हि लोकनम सूर्यात्मः आदिकृतहरिः सर्ववेदक्रियामूल ऋषिभिर्बहुदोदितः कालदेशक्रियाकर्तः करणम खाद्यमागमः द्रव्यं फलमितिः ब्रह्मण नवदोक्तः च या हरिः द्वादशसु भगवान् कालरूपतृक् लोकतन्त्राय चरधे पृथक् द्वादशभिर्गणैः तारकृतस्थले हेतिर्वासुके रथकन्मुने वरस्य तुम्बुरिति मधुमासम नयन्त्यमि अद्यमः फलः अदौजः प्रहेति पञ्चकस्थले
नारद कच्छनीरश्च वयन्त्येते स्म माधवं यत्र हि पौरुषे योहात् रक्षको मेनका अतस्मनः इति हेदे शुक्लमासम नयन्त्यमि वसिष्ठवर्णः रम्भः सकजन्यस्तदा हुहुः सुखचित्रस्पणश्चैव शुचिमासम नयन्त्यमि इन्द्रविश्वासवसुस्रोतः येलापत्रस्तदाङ्गिराः प्रम्लोचः राक्षस वाल्यो नवो मासं नयन्त्यमि विवस्वान् वक्रसेनस्य व्याघ्रः आसारणो मृगः अणुम्लोचः शङ्खपालो नवस्याख्यं नयन्त्यमि वोषाधनञ्चयोपादशुषेणः सुरुचिस्तथा वृदा चै गौतमस्य देहे तमो दवो मासं नयन्त्यमि कृतवच्च भरद्वाजः पर्जन्यः सेनचित् तथा यस्व ऐरावतश्चैव तपस्याख्यं नयन्त्यमि आतांसुः काशिवदाक्ष्य गतसेनस्य तदर्वशिः वेत्य च शत्रुमहासङ्गः सहोमासं नयन्त्यमिः भगः स्फूर्जो अरिष्टनेमि रूर्न आयुश्च पञ्चमः कर्कोडकः पूर्वचित्तिः पुष्यमासं नयन्त्यमि त्वष्टः रुचिकतनय कम्बलश्च तिलोत्तमा ब्रह्मवेदो आदशतचित् तत्रष्टः ईशम्बरः विष्णुरास्पतरो राम्भः सूर्यस्पर्शाश्च सत्यचित् विश्वामित्रः महाभेद ऊर्जमासम नयन्त्यमि एता भगवद विष्णुरादित्यस्य विभूतिः स्मरदम सञ्जयोर्नृणाम हरन्त्यं यंहो दिने दिने पादसस्पभि मासेषु देवो असो षड्भिरस्य वै शरणसमन्तात् अनुते परत्रेहच्च सन्मतिं सामरुक्यजुर्विस्तल्लिङ्गऋषय संस्तुवन्त्यमुं गन्धर्वांस्तं प्रहायन्ति रुद्यन्तां सरसो अकृतः उन्नह्यन्ति रथं ग्राहः कामञ्ज्य रथयोजकाः चोदयन्ति रथं पृष्ठे नैऋतः बालसारिणः बालगिल्यः सहस्राणिः षष्टिर्ब्रह्मर्षयामलः पुरतो अभिमुखं यान्ति स्तुवन्ति स्तुतिभिर्विपुम् एवं क्षणादिनिधनं भगवान् हरितेश्वरः कल्पे कल्पे स्वमात्मानमव्यह्य लोकान् अवत्यजः इति श्रीमद्भागवते महाभारते संहितायां देवतादशस्कन्धे आदित्यव्यूह विवरणं नामैकादशाध्यायः श्रीहरिः கோபிகாஜீவன கோவிந்த கோவிந்த. இப்போ 12வது ஸ்கந்தம் ரொம்ப 12வது அத்தியாயம் ரொம்ப முக்கியம். 12வது ஸ்கந்தத்தில் 12வது அத்தியாயம் ரொம்ப முக்கியம். அதாவது பாகவதம் பூரா இது என்னென்னா சம்ஷேபமாக பாகவதம் பூரா விளக்கியிருக்கு இந்த அத்தியாயத்தில். இந்த அத்தியாயம் கேட்டால் படித்தா பாகவதம் பூரா கேட்ட பலன் கிடைக்கும் அப்படின்னு மகான்கள் சொல்லியிருக்காங்க. இந்த அத்தியாயம் படிக்கலாம். இது ரொம்ப முக்கியமான அத்தியாயம். 12வது அத்தியாயம் 12வது ஸ்கந்தம் 12வது அத்தியாயம் ரொம்ப முக்கியமாக படிக்கணும். அப்படியே ஃபாலோ பண்ணால் நல்லது. அப்படியே கேட்டாவே புண்ணியந்தான். அதத்வாதசாத்தியாயः सुदुवाच नमो धर्माय महदे नमो कृष्णाय वेदसे ब्राह्मणित्य नमस्कृत्य धर्मान् पक्षे सनातनान् एतत्त्वकथितं विप्रः विष्णुश्चरितम् अद्भुतं भवद्भिर्यतहं पृष्टः नराणां पुरुषोचितम् अत्र संकीर्तितः साक्षात् सर्वपापहरो हरिः नारायण ऋषिकेश भगवान् सात्वतां पतिः अत्र ब्रह्म परं गुह्यं जगतः प्रभवाप्ययं ज्ञानं च तत् उपाख्यानं प्रोक्तं विज्ञानसंयुतं भक्तियोः समाख्यातः वैराग्यं च तदाश्रयं पारीक्षितम् उपाख्यानं नारदाख्यानम् एव च प्रायोपवेशो राजर्षिर्विप्रशापात् परीक्षितः सुखस्यः ब्रह्मर्षभस्य संवादस्य परीक्षितः योगधारणयोत्क्रान्तिः संवादः नारदाचयो अवधारणगीतं च सर्गः प्राधानिको अकृतः विद्रोत्तवसंवादः शैत्रमैत्रेयस्ततः पुराणसंहितां प्रश्नो महापुरुषस्य संस्थितिः ततः प्राकृतिकः सर्गशब्दः वैकृतिकाश्च ये ततः ब्रह्माण्ड संबुधिर्वैराजः पुरुषोक्तः कालस्य स्थूलसूक्ष्मस्य गति पद्मसमुद्भवः उत्तरणे अम्बोधो हिरण्याक्षवदो यतः उत्वदजक् अवाक्सर्गः वृत्तसर्गस्तदैव च अत्तनारिणरस्यादः यतः स्वयं भुवो मनुः तदरूपच्छया स्त्रीणामात्या प्रकृतिरुत्तमा सन्तनः धर्मपत्नेन कथमस्य प्रजापतेः अवतारो भगवतः कपिलस्य महात्मनः देवहूत्या च संवादः कपिलेन च धीमता नवब्रह्मसमुत्पत्तिर्दक्षयज्ञविनाशनं भवस्य चरितं पश्चात्पूर्वतो प्राचीनबर्हिषः आतस्य च संवादस्ततः प्रयेव्रतं तुजः नाभस्तुतानु सहितं वृषभस्य भरतस्य च तीव्रवर्षसमुत्राणं गिरिनत्युपवर्णनं ज्योतिश्चक्रस्य संस्थानं पातालनरकस्थितिः दक्षजन्मः प्रचेदेभ्यः तत्पुत्रेण च सन्ततिः
यदहो देवासुर नरस्त्यजंग नख नखककादयः फाष्टस्य जन्मनिधनं पुत्रयश्च तदे जित्तजः दैत्यस्वरस्य तद्दमं प्रहृतस्य महात्मनः मन्वन्तरानुघटनं गजेन्द्रस्य विमोक्षणं मन्वन्तर अवतारश्च विष्णुर्हयशिरादयः कौर्मम दान्वन्तरं माप्स्यम वामनं च जगत्पतेः क्षीरोदमथनं तत्पथं रुदात्त दिवौगसम देवासुरमहायुद्धं राजवंशानि कीर्तनं यक्ष्माको जन्म तत्वंशः सत्यं नस्य महात्मनः किलोवाक्यानं मात्रोक्तं तारोवाक्यानं एव च सूर्यवंशान् कथनं शशातहत्या मृगातिः सौगन्यं चादसर्जातेः खगुस्तस्य च धीमतः कल्पाङ्कस्य च मन्तातो सौबरिः सकलस्य च सकलस्य रामस्य कौसलेन्द्रस्य चरितं किल्बिषापहं निमेर अङ्गपरित्यागो जनकानामञ्च सम्भवः रामस्य भार्गवेन्द्रस्य निःशत्रुकरणं बुभः ऐलस्य सोमवंशस्य एदनहस्य च रामस्य भार्गवेन्द्रस्य निःशत्रुकरणं बुभः ऐलस्य सोमवंशस्य एदनहस्य च दौशन्तिर्वदस्याभिः सन्तनस्तत्सुतस्य च यज्येष्ठपुत्रस्य यदुर्वंश अणिकीर्तितः यदा यत्रावतीर्न भगवान् कृष्णाख्यो जगदीश्वरः वसुदेव गृहेर्जन्म तदोवृत्तिश्च गोकुले तस्य कर्माणि अपाराणि कीर्तितानि असुरत्विषः बोधनासु भयपाणम सकटोच्चाटनम शिशोः तृणावत्तस्य निष्पेषस्ततिवः भगवत्सयोः तेनकस्य सह प्रादुः प्रणमस्य च संशयः प्रणमस्य च संशयः पवनं च परित्राणम दावग्ने परिसर्पतः तमणम काळियस्याहे महाकिरणन्दमोक्षणम् पदचर्यां तु कन्याणां यत्र दृष्टावचितो धृतिः प्रसादो यज्ञपत्युभ्य विप्रणम चाणुदापणम गोवर्तनोत्तारणमच्च शक्रस्य सुरपेरदः यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडाच्च रात्रिषु सङ्गसूरस्य मुदर्पत्तिर् वद अरिष्टस्य केशिनः अकुलरागमनं पश्चात् प्रस्थानं रामकृष्णयोः रजस्त्रेणं विलापस्थः मधुरालोघनं ततः गजमुष्टिक चाणुरः कंसादिनं च यो वदः मृतस्य आनयनं सुणः पुनः शान्तिपणे पुरः मधुरायम निवसदः यदुचक्रस्य यत्प्रियं कृतम् उत्तवरामाप्यां युधेन हरिणध्वजः जरासन्धसमानेन सैन्यस्य बहुशो वधः वादनं यवनेन्द्रस्य कुशस्थल्य निवेशनम् आदानं पारिजातस्य सुधर्मायः सुरालयात् ऋक्मिण्यः ऋणं युत्तेः प्रमत्य त्रिशतो हरेः हरस्य जुम्बणं युत्तेः बाणस्य भुजगन्तनं प्राज्योतिषपतिं हत्वा कन्याणं हरणं चदेत् चैत्यपौण्डक शाल्वणं तन्दभक्तस्य दुर्मदेः शम्भुर्होत्विविध पौपीडो मुरपञ्चजनादयः माहात्म्यं च वतस्तेषां वारणास्याश्च दाहनं वारावधरणं वमेन निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहारः स्वकुलस्य च उत्तमस्य च संवदः वासुदेवस्य चात्पदः यत्रात्मविद्या खिला प्रोक्तः धर्मविनिर्णयः तदमत्यपरित्याग आत्मयोहानुपावतः युगलक्षणवृत्तिस्थः खलु ऋणमुपप्लवः चतुर्वेदस्य प्रलयः उत्पत्तिस्त्रिविधा तदा देहत्यागश्च राजर्षि विष्णुराधस्य धीमतः सागप्रणयनं ऋषिर्मार्कण्डेयस्य तत्कथा महापुरुषविन्याससूर्यस्य जगदात्मनः इति चोक्तं त्वजश्रेष्ठ यत्पृष्टाहं इहास्मि वः लीलावतारकर्मणि कीर्तिदानीः सर्वशः पतितः स्खलितश्चात् श्रुत्वा विश्वब्रह्मणे हरये नमः हरये नमः हरये नमः इत्यमुच्यते सर्वपादकात् साङ्गीत्यमाण भगवान् अनन्तः सुदानुभाव वसनं हि वंसाम प्रवेश्य चित्तं विदुनात्यशेषं यथा तमो अर्क अप्रमेवादिवादः वशागिरस्तः हसदीरसत्कथा न कथ्यते यत् भगवान् अधोक्षजः तदेव सत्यं तदैव मङ्गलं तदेव पुण्यं भगवत् गुणोदयं तदेव संयम रुचिरम नवं तदेव सस्वर्ण मनसो महोत्सवं तदेव सौहार्दनवसौ क्षणमं नृणाम यदुत्तमश्लोक यशानि गीयते न तत् वशश्चित्र पदं हरेर्यशो जगत्पवित्रं प्रकृणीतकर्हिचित् तत् त्वांशदित्तं न तु हंससेवितं यत्त्वाच्युतस्तत्र हि साधुवामलः सवाक्यसर्गः जनताकव्यसम्प्लवो यस्मिन् प्रतिश्लोकम् अवत्तवत्यपि नामानि अनन्तस्य शङ्कितानि यत् शृण्वन्ति गायन्ति
गृह्णन्ति सातवः नैष्कर्म्यम् आप्तच्युत पापवर्जितं न शोभते ज्ञानमणं निरञ्जनं गुणपुनः शाश्वत अपत्रमेश्वरे नश्यत्पितं कर्म यतप्यनुत्तमं यशस्वियां येव परिश्रम परहो वर्णासमाचार तपस्वतादिषु अविस्मृतिः श्रीधरपादपद्मयोः गुणानुवाद श्रवणादिभिर्हरेः अविस्मृतिः कृष्णपदारविन्दयोः शृणत्यपत्राणि समं तनोति च सत्त्वस्य शक्तिमें परमात्मभक्तिमें सत्त्वस्य शक्तिमें परमात्मभक्तिमें ज्ञानं च तद्विज्ञान वैरागयुक्तं योगं विद्युता क्रिया बतः परिभागः यश्चस्मदात्मन् अखिलात्मप्रबोधं नारायणं देवम् अदेवमीशम् अधस्वभावः वजदा विवेश्य अहं च सस्मारितम् आत्मतत्त्वं स्वतं परामहे परमश्री वक्त्रात् प्रायोपवेशे प्रबधे परीक्षितः सतस्य ऋषिणां बहुलं च शृण्वताम् एतत्पः गदं विप्रः कदनीयोरुकर्मणः माहात्म्यं वासुदेवस्य सर्वाशुभविनाशनं ययेवं सावये नित्यं यामक्षणम् अनन्यदीः श्रद्धावान् यो अनुशृणुयात् पुनाति आत्मानं ये वत्सः तादस्यां एकादश्यामवः शृण्वन् आयुष्यवान् भवेत् पठन्त्यश्नुन् प्रयतस्ततः भगवत्यापातकी पुष्करे मधुरायं च त्वारवत्यां यतात्मवान् ववश्य संविदां यदां फलित्वः मुच्यते भवभयात् देवदामणिः सिद्धपतरः मानवो यद्रवः यच्छन्ति कामान् कृणतः शृण्वतः यस्य कीर्तनात् च यजंस सामान्यः त्वजो आदित्यानुविन्दते मधुकुल्यः कृतकुल्यपयकुल्याश्च तत्फलं पुराणसंविदां वेदाम् आदित्यप्रयदो तुजः रक्तं भगवदा यत्तुः तत्पदं परमं जजेत् विप्रः आदित्याप्नुयात् प्रज्ञां राजन्योदितिं मेखलां वैश्यनिधिपतित्वं च सुत्रः सुत्येत पादगात् कलिमलसंहतिकारणो अखिलेशो हरिर्यतरत्र न गीयते क्षपिक्ष्णम् इषतुः पुनर्भगवान् आशिषमूर्तिः परिबलितो अणुपदं कदा प्रसङ्गैः तमहम् अजम् आनन्दम् आत्मतत्त्वं जगत् उदयस्थिति संयम आत्मशक्तिं त्युपदिविर अज शक्र संगरात्ये दरपसितमच्युतम नदोस्मि उपचित नवशक्तिभिः स्व आत्मन्य उपरचित स्थिरजङ्गमाय भगवत उपलब्धिमात्रधाम्ने सुरऋषभाय नमः सनातनाय स्वसुखनिपृतच्छेदस्तद्व्युतस्तान्य भावो अप्यजितं रुचिरलीला कृष्ट सारस्तदीयं यतनतः कृपया यस्तत्त्वदीपं पुराणं तमखिलव्यजनग्नं व्याससूनं नतोऽस्मि इति श्रीमद्बाहुति महापुराणपारमंस्यां संहितां द्वादशस्कन्ध अर्थनिरूपणं नाम द्वादशोऽध्यायः श्री हरि नमः श्री हरि नमः गोविकार्जुनस्मरण गोविंद गोविंद இப்போ இந்த அத்தியாயத்தோட இப்போ 13வது அத்தியாயத்தோட இப்போ பூர்த்தி அடையுது பாகவதம் மூலபுராணம் படிச்சிடலாம் अदत्रयोदशाध्यायः सुदवाच यं ब्रह्मः वरुणेन्द्र रत्नमर्धास्तवन्ति दिव्यैः स्तवैर्वेदैः साङ्गपदक्रमो उपनिषदैर्गायन्ति यं धामकः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तन्न विदः सुरासुरगणः देवाय तस्मै नमः पृष्ठे प्राम्यदमन्तर् गिरिक्रावाक्र खण्डुयनान्नित्राळु कमलाकृतिर्भगवद श्वासानिला पान्तवः यत्संस्कारं कालानुवर्तनं वसात् वेलानिवेदाम्बसां यादयादम् अदन्त्रिदम् जलनिधनाद्यापि वर्षां यदि पुराणसंख्या सम्बुधिम् अस्य वाच्यप्रयोजने दानस्य माहात्म्यं पाठादेश्च निबोधतः ब्राह्मम् अससकर्षाणि पात्रं पञ्चोनषष्टि च श्रीवैष्णवं त्रयोविंश च चतुर्विंशति शैवकम् अथाष्टः दशाष्टौ श्रीभागवतं नारदं पञ्चविंशतिः मार्गण्डं नववाहनं च दशपञ्च चतुर्शतं चतुर्दशभविष्यं स्यात् तथा पञ्चशतानि च दशाष्टव ब्रह्मवैवर्तम लिङ्गमेकादशैव तु चतुर्विंशति वाराहं सहर्षकं स्कान्दं शतं तथा सदा स्कान्दं शतं
तदा चैकं वामनं दशकीर्तितं कौर्मं शब्ददशाख्यातं मात्स्यं तत्तु चतुर्दश एकोनविंशत् सौवर्णं ब्रह्माण्डं द्वादशैवतु एवं पुराणसन्दोहः चतुर्लक्ष उदाहृतः तत्र अष्टादश सागरसम श्रीभागवतमिष्यते इदं भागवत पूर्वं ब्रह्मणः नाभिपङ्कजः सदाह भवपीतः कारुण्यात् सम्प्रकाशितम् आदिमत्यावसानेषु वैराग्याख्यानसंयुतं हरिलीला कथाप्रादं मृदानन्दितसत्सुरं सत्सुरं सर्ववेदान्तसारं यत् ब्रह्मात्मैकत्वलक्षणम् अस्तिदीयं ब्रह्मगैत्वलक्षणं वस्तुदीयं तन्निष्ठं कैवल्यैकप्रयोजनं बौष्टवात्पत्यं पौर्णमास्यं हेमसिंहसमन्वितं दादादियोः भगवदं स यादि परमं गतिं राजन्ति तावदन्यानि पुराणानि सतां करेः यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परम सर्ववेदान्तसारं हे श्रीभागवतं विच्यते तत्र सामृतस्य नान्यत्र स्यात् तदिक्वचित् निम्नगानं यदा गङ्गः देवानामच्युतो यदा वैष्णवानां यदा सम्भवः पुराणानाम् इदं तदा क्षेत्रं चैव सर्वेषां यदा काशी ह्यनुत्तमः तथा पुराणव्रातानां श्रीमद्भागवतं तुजः श्रीमद्भागवतं पुराणममलं यत् वैष्णवानां विप्रियं यस्मिन् पारमहंस्यम् एकम् अमलं ज्ञानं परं गीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं तत्शृण्वन् विपठन् विचारणं परमभक्तिः विमुच्य नरः कस्मै येन विभासितो अयमदुर्हो ज्ञानप्रदीपस्फुरा तत्रूपेण च नारदाय पुनः कृष्णाय तत्रूपिणा योगीन्द्राय न तदात्मनाथ भगवत्रादाय कारुण्यदस्तच्युत्तम विमलं विशोकम् अमृतं सत्यं परम धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे एदं कृपया कस्मै व्यासचक्षे मुमक्षवे योगीन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसारसर्वदष्टं यो विष्णुरादममुमुचत् योगीन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसारसर्वदष्टं जो विष्णुरादममुमुचत् योगीन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसारसर्वदष्टं जो विष्णुरादममुमुचत् भवे यथा भक्तिः पादयोस्तव जायते तदा कुरुष्व देवेश नादस्त्वं नो यत प्रभो भवे यथा भक्तिः पादयोस्तव जायते तदा कुरुष्व देवेश नादस्त्वं नो यत प्रभो भवे यदा भक्तिः पादयोस्तव जायते तदा कुरुष्व देवेश नादस्त्वं नो यत प्रभो नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामदुःखशमनः तं नमामि हरिं परं नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामदुःखशमनः तं नमामि हरिं परं नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामदुःखशमनः तं नमामि हरिं परं राम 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 श्रीमद्भागवते महापुराणे वैयासिक्यम् अष्टादशसागरस्यं पारमहंस्यं संहितायां द्वादशस्कन्धे त्रयोदशाध्यायः इति द्वादशस्कन्धसमाप्तः सम्पूर्णो अयं ग्रन्थः तदीयं वस्तु गोविन्द तुभ्यमेव समर्पये तेन त्वदङ्घ्रि कमले तदिं मे यश्च शाश्वतीं मे तमत्पदं बालकम् अम्बुजक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्मं गलसोऽपि कौस्तुभं पीताम्बरं शान्तपयोधसौभगं महार्कवैदुर्यकिरीटकुण्डलत्पिशापरिष्वक्तसहस्रकुण्डलम् उत्तमकाञ्चङ्गतकङ्कणादिभिः विलोचमानं वसुदेव ऐक्षते स विस्मयत्पुल्लविलोचनो हरिं सुदं विलोक्याणगतुन्दिभिस्तथा कृष्णावतारोत्सव सम्भ्रमस्पृशन् मुदात्युजप्यायुधमाप्लुतापगवाम आदिनमस्तोदवतार्य पुरुषं परं नदाङ्गकृतिः कृताञ्जलिः स्वरोचषा भारतसोदिकाकृखं विरोचयन्तं गदभिः प्रभाववित् श्रीमद्भागवत महापुराण प्रथमस्कन्धः प्रथमोऽध्यायः जन्मात्रस्येदान्वयात् ततश्चार्तेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्स्वर्गः तेजोवारिमृतां यदा विनिमयो यत्र त्रिसर्गामृषा धाम्ना स्वेन सदा निरस्तकुहकम् जन्मात्यस्येदन्वयात् ततश्चार्तेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्स्वर्गः तेजोवारिमृतां यदा विनिमयो यत्र त्रिसर्गामृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि जन्मात्यस्येदान्वयात् ततश्चार्तेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्स्वर्गः
तेजो वारिमृतां यदा विनिमयो यत्र त्रिसर्गो अमृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि सर्वं श्रीकृष्णार्पणमस्तु राम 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 रामार्पणमस्तु राम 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 सीतापदे राम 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 श्री रामनाथ सिंह की जय। स्वस्ति प्रजाप्य परिपालयन्तं न्यायेन मार्गेण महिमहिषः कोब्राह्मणप्य सौमस्त नित्यं लोका समस्ता सुखिनो भवन्तु। कायेन वाचा मनसिन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावत् करोमि यत् सकलं परस्मै नारायणायति समर्पयामि। இதோட பாகவதம் பூர்த்தி அடையுது. 12 ஸ்கந்தம் பூர்த்தி அடைஞ்சிச்சு. மூலபாராயணம் 7வது நாள் பாராயணம் பூர்த்தி அடைஞ்சது. பகவன் நாம விஷ்ணு சஹஸ்ரநாமம் சொல்லி முடிக்கிறது முறை. ஆனால் 3 தடவை ராம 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 ராமா சொல்லிட்டா விஷ்ணு சஹஸ்ரநாமம் சொன்ன பலன். அதனால் இப்போ ராமநாமம் சொல்லிட்டோம், அதுவே போதுமானது. இந்த ராமநாமமே விஷ்ணு சஹஸ்ரநாமம் சொன்ன பலன் கிடச்சிடுச்சு. அதனால் நிறைய ராமநாமம் சொன்னாவே எல்லா நாமத்தினுடைய பலனும் கிடச்சிடும். ராம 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 எல்லா நாமங்களும் இந்த ராமநாமத்தில் அடங்கும். சரி, அதனால் ராமநாமம் சொல்லி பூர்த்தி பண்ணிப்போம். ராம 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 ராம் 3 தடவை ராமநாமம் சொன்னால் ஒரு விஷ்ணு சஹஸ்ரநாமம் சொன்ன பலன். அதனால் நம்ம நிறைய ராமநாமம் சொல்லலாம். ராம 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 ராம் ராம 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 ராம் ராம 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 ராம். அருமையான பாகவதம் நிறைய ஆத்ம ஞானம், ஆத்ம தத்துவம் நிறைஞ்சிருக்கக்கூடிய விஷயம். அதே சொல்ல பக்தி சொட்ட சொட்ட இருக்குது. கிருஷ்ண பக்தியை எப்படிலாம் அனுபவிக்கிறாங்க பக்தர்கள், யசோதை கோபிகள்லாம் எப்படி அனுபவிக்கிறாங்கன்னு அப்படியே பார்த்தோம்னாவே ஆனந்தமாக இருக்கும். அதனால் ரொம்ப பிரயோஜனம் உள்ளது. பெரிய பெரிய கஷ்டங்களை எல்லாம் நிவர்த்தி பண்ணக்கூடியது பாகவதம். எவ்வளோ பெரிய சங்கடங்கள் ஆனாலும் அத்தனையும் சொப்னத்துக்கு சமமாக நினச்சிட்டோம்னா அது இல்லாமல் போயிடும். அந்த கஷ்டமானது ஒரு நிமிஷத்தில் தொலைச்சி எடுத்துடுறாங்க. இந்த பாகவதத்தில் அந்த ஆத்ம ஞானத்தில் அருமையான கருத்துக்கள் நிறைந்த தொட்டடம்லாம் இந்த பாகவதம் ஞானத்தை உபதேசம் பண்ணக்கூடியது, பக்தி உபதேசம் பண்ணக்கூடியது, வைரக்கியத்தை உபதேசம் பண்ணக்கூடியது. எவ்வளோ பெரிய துன்பங்கள் இருந்தாலும் ஒரு 2 ஸ்லோகம் பாகவதம் படிச்சிட்டோம்னா உடனே அந்த துன்பம்லாம் தொடைத்தெடுக்கப்படுகிறது. மனசை சுத்தமாக்கிடுது. ஏன்னா இந்த தேகத்துக்கு சம்மந்தமானது, மனசு சம்மந்தமானது நான் இல்லையே, நான் ஆத்மஸ்வரூபமாச்சு, இதெல்லாம் எனக்கு சம்மந்தம் இல்லையேன்னு ஒரு நிமிஷத்தில் இதெல்லாம் கனவு அல்லவா அப்படின்னு தூக்கி போட தெரிஞ்சுக்கிட்டா ஒன்றுமே இல்லாமல் போயிட்டு அந்த துக்கமெல்லாம். அந்தளவுக்கு ரொம்ப பவர்ஃபுல் பாகவதம். தொடர்ந்து பாகவதம் பாராயணங்களுக்கு ஆத்ம ஞானம் சித்திக்கும். ஆத்ம ஞானம் சித்திகளுக்கு கிருஷ்ண பக்தி அதிகரிக்கும். ரொம்ப விசேஷம் பாகவதம். அதனால் நித்தியம் பாகவத சேவையா சதா சேவியா ஸ்ரீமத் பாகவதி கதா. அதனால் பாகவத கதையை சேவிங்க. பாராயணம் பண்ணது உங்களுக்கு எந்த அளவுக்கு புரியும்னு தெரில, அதான் முடிஞ்ச வரைக்கும் படிச்சிருக்கேன். இதை நீங்கள் அப்படியே புஸ்தகம் வச்சு ஃபாலோ பண்ணலாம், ரொம்ப நல்லது. சரி, அப்படியே ஃபாலோ பண்ணாவே நீங்கள் அடிக்கடி நீங்கள் சப்தாகம் பண்ணலாம் வீட்லேயே. அதனால் அப்படி செய்யுங்க. சரி, ராம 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 ராம. இந்த பாகவதம் கேட்ட பலன், இந்த பாகவதம் படித்த பலன் எல்லாருக்கும், படித்தவங்க கேட்ட எல்லாருக்குமே பகவான் சகல க்ஷேமங்களும் சகல மங்களங்களையும் அனுகிரகம் பண்ணணும். சகல சுபிக்ஷங்களும் அனுகிரகம் பண்ணணும். அதிகமான ஆயுஷ அபிவிருத்தி செய்யணும். நல்ல தனதாந்திய விருத்திகள், குடும்ப விருத்தி, தனதாந்திய விருத்தி எல்லாம் அதிகரிக்க செய்யணும். எல்லா இடத்துலையும் குடும்பத்தில் ஒற்றுமை ஏற்படணும். எல்லார் மனசும் இந்த கலிகல்மஷம் இருக்கக்கூடாது. களிமலத்தை அபகரிக்கணும். எல்லார் மனசுலேயும் சாந்தி ஏற்படணும், நிம்மதி ஏற்படணும், நல்ல செல்வம் செழிக்கணும், மனசில் சந்தோஷம் இருக்கணும். கிருஷ்ண பக்தி அதுக்கு மேலே எல்லாத்த விட பெரிய வரம் என்னென்னா கிருஷ்ண பக்தி மேலும் மேலும் அதிகரிக்கணும், பகவானிடத்தில் பக்தி அதிகரிக்கணும் அப்படின்னு பிரார்த்தனை பண்ணிட்டு இப்போ பூர்த்தி பண்ணிவிடுவோம். ராம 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 ராம